ఓం గురుభ్యో నమః శ్రీ మహాగణాధిపతయే నమో నమః హరి ఓం ఓం గణానాన్వా గణపతిం హవామహే కవిం కవీనాం ఉపవస్వస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద శృణ్వన్నోతిభిస్సేదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాదనేవతి ధీనామ విత్రయవతో గురుబ్రహ్మ గురువిష్ణు గురుదేవో మహేశ్వరః గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః శ్రీ గురుభ్యో నమః హరి ఓం ఓం మమ ఆజ్ఞావర్చార్విహవే స్వస్తవయంతవేంధానాస్తనవం పుషేమ బాహ్యం నమంతాం ప్రతిసచ్చదస్రత్వయాధ్యక్షేణ ప్రతనాదయేమ మమ దేవా విహవే సంత సర్వయింద్రావంతో మరుతా విష్ణురగ్నిః మమ అంతరిక్షమరుగోర్విణమాయుజంతాం మయ్యాసీరస్తు వై దేవహూతిః దేవ్యా హోతారావణిషन्तपोर्विरिष्टास्यापदुर्वासवीराः मह्यं गीयन्तं मयानि हव्यागोचः सत्यामनसो मे अस्तु येनो मानिकां तद्वचरहं विश्वे देवासो अधिवोचता मे देवी षडुर्वीरणकृणोति विश्वे देवास वीरयुद्धम् माहास्महि प्रजयामातनोभिर्मारधामध्यहृदय सोमराजन् अग्निर्मण्यं प्रतिदम्बरस्तादत्तो गोपाः परिवाहिनस्तुम् प्रत्यञ्जयन्ति निकुतः पुनस्ते मह्यां चित्तं प्रबधाविने सुतो धाता धातॄणां भुवनश्च यस्पतिर्देवगं सवितारमहमाज्याहुम् इमं यज्ञमस्वनो वा बृहस्पतिर्देवाः पान्त यजमानन्यद्धात् उर्वजानो महिषः सर्मयगं सदस्मिन् हवे पुरुहोतः पुरुक्ष सनः प्रियाये हर्ये श्रवणेन्द्रवाणोरीरिषमपराधाः येन सपत्ना अपदय भवन्तीन्द्राग्निभ्याम् ओपादामहेतान् वसव रुद्र आदित्य अपरस्पुसमोग्रम् चेत्तारमथराजमकृण्ण अर्वाञ्चमिन्द्रमुतो हवामहे योगोजुत्थनति स्वजिज्ञः यमन्नो यज्ञम् विहवेशस्व सकुर्मो हरिवमेतनन्द्व देवीम् वा तपदनीम् तदेवास्ताम् विस्वरूपा पशो वदन्ति स्थानामन्त्रेशमोर्जन्धहानाधेनुर्वाकस्मान्नमुदस्तदैतो अयम् मुहूर्तः शुमुहूर्तो अस्तु शुमुहूर्तकाले सूर्यादिनान्नवानां ग्रहाणाम् अत्यन्तानुकूल्यता फलसिद्धिरस्तु ओम अभोत्रपवित्रवा सर्वस्ता अंगदवा यस्मरेत्नं पुण्डरीकाक्षमाभ्यान्तररुचिः पुण्डरीकाक्षमण्डरीकाक्षमण्डरीकाक्षाय नमः आजम्या ओम केशवाय स्वाहा ऋषिकेशाय नमः पद्मनाभाय नमः दमोदराय नमः संकेशाय नमः देवाय नमः प्रज्ञानाय नमः पुरुषोत्तमाय नमः दक्षाय नमः महिमाचलाय नमः नाथाय नमः उभयेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तु भूतजाः यदेवं भार्गः दशमृदना ब्रह्म कर्म समारभे प्राणानाम्य ओम भूः ओम भवः स्वः ओम महः ओम जलः ओम तपः ओम मृत्युः तसुरे एज्यवर्गो देवस्यते धियोयन प्रचोदयादो मम पूज्योतिर्समुद्र ब्रह्मवोर्भोस्वरम् उवातरदक्षेद्भरः श्री परमेश्वरस्य परमेश्वर प्रेत्यर्थं शुभाभ्यां शुभे शुभमुहूर्ते श्री महाविष्णुराज्ञा प्रवर्तमानस्याम् आद्य ब्रह्मणः द्वितीयप्रार्थेश्वरः वैवस्वन्मन्त्रे कलियुगे प्रथमवादेयं भूद्वीपे भरतवर्षे भरतखण्डे वेरोः चतुर्भागे श्रीशैलस ईशान्य प्रदेशे कृष्णागोदावर्योर्मध्य प्रदेशे समस्त देवता ब्राह्मण हरिहर गुर्जन सन्तो अस्मिन् वर्तमाने वर्गचान्द्रबाणेन श्री पराभवनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ आषाढमासे शुक्लपक्षे एकादश्यां वासरः स्थिरवासरे सुमनक्षत्रे शुभयोगे शुभकरण एवं गुणविषयमिष्टायां सुमतो श्रीमान् सुमतः शिवस्वगोत्रोद्भोक्य वेंकट सुब्बय्य सूर्यमणिकण्ठ राजीवतेजस्वरमध्यस्य धर्मतेजस्मस्य श्रीदेवी नामधोत्याः ऐश्यावृद्धं श्रीमान् सुमतस्य पालकाय गोत्रोद्भोस्य साईराम नामधेयस्य शिरीष वेदांश नामधेयस्य सांभा नामधेयस्य लक्ष्मी नामधेयस्य वेंकटेश नामधेयस्य दीपिका नामधेयस्य हार्विका नामधेयस्य सहरी नामधेयस्य आद्या नामधेयस्य अश्वित नामधेयस्य पणेन्द्र नामधेयस्य रजनी नामधेयस्य हरिकृष्ण नामधेयस्य मणिसंतोष विवेक नामधेयस्य सकलशिवतं शिवांस्पदः षण्णकुलगोत्रोद्भोस्य गोपीकृष्ण नामधेयस्य भवानी नामधेयस्य हर्षिणी नामधेयस्य मनस्विनी नामधेयस्य वेहन कृष्ण नामधेयस्य सकल श्रेयोभिवृद्धौ शिवांस्पदः नागेश्वर गोत्रोद्भोस्य कृष्णाराव नामधेयस्य उषा कल्याणी नामधेयस्य रोनिशा नामधेयस्य शरीर संपूर्ण आरोग्यता सिद्ध्यर्थम् ऐश्वर्याभिवृद्ध्यर्थम् श्री वेंकटेश्वर देवतानुग्रह प्रसादितं श्रीवांस्पदः येरुवाकल गोत्रोद्भोस्य रघुरामय्य नामधेयस्य नीलिमा नामधेयस्य साई सुमित्र नामधेयस्य सुनीता चौधरी नामधेयस्य पूर्ण प्रसक्ति श्री सत्य सूर्य नामधेयस्य राम सुजित नामधेयस्य सकल शिवचितं संपूर्ण आरोग्यता सिद्ध्यर्थं कलिंग गोत्रोद्भोस्य पीराव नामधेयस्य तेज नामधेयस्य काली नामधेयस्य प्रीति नामधेयस्य दैविक नामधेयस्य कुटुंबानां संपूर्ण क्षेमस्थैर्य धैर्य वीर्य विजय अभयारोग्य सर्वजितं श्रीमातः ताटिपाल महर्षि गोत्रोद्भोस्य जयकोटेश्वर नामधेयस्य योगिता नामधेयस्य बाली यशोवर्धन नामधेयस्य मुकेशवर्धन नामधेयस्य महेशवर्धन नामधेयस्य शरीरारोग्यता सिद्ध्यर्थं सकलशिवचितं सीमांसपदः श्रीधर सगोत्रोद्भोस्य श्रीकुन्तरानामधेयस्य धनलक्ष्मीनामधेयस्य सुनीतानामधेयस्य नरेन्नामधेयस्य
सकलश्रेयवृद्धं शिवान्तः कौशिकगोत्रोद्भवश्च नागेश्वराणामध्यश्च आयुरारोग्येश्वर्यावृद्धं ब्रह्मराम्बाणामध्यश्च श्रीमकप्रियाणामध्यश्च नागसूर्यतेजनामध्यश्च सकलश्रेयवृद्धं शिवान्तः मार्कण्डेयगोत्रोद्भवश्च साईकृष्णानामध्यश्च सत्यपलुगुणानामध्यश्च दन्नवी श्रीमहालक्ष्मीनामध्यश्च मोक्षिदानामध्यश्च सत्यनारायणामध्यश्च शीघ्रमेव नूतन गृह प्रवेश योग्यता सिद्ध्यर्थं श्रीमान्तः गर्गेशगोत्रोद्भवश्च सुब्रह्मण्यनामध्यश्च गर्गेशगोत्रोद्भवश्च रमादेवीनामध्यश्च गर्गेशगोत्रोद्भवश्च सकुटुम्बानां श्रीमान्तः गौतमसगोत्रोद्भवश्च श्रीनिवासनामध्यश्च श्रीविद्यानामध्यश्च श्रीनिकेतनामध्यश्च सकुटुम्बानां श्रीमान्तः धनं कौलगोत्रोद्भवश्च अंजलिनामध्यश्च सुनीतानामध्यश्च ज्ञानेश्वरनामध्यश्च सुरकानामध्यश्च सकलश्रेयवृद्धं श्रीमान्तः गुट्टिपालगोत्रोद्भवश्च श्रीनिवासनामध्यश्च स्वर्णलक्ष्मीनामध्यश्च छायांकेश्वर नामधेयश्च सकलश्रेयवृद्धं कश्यपगोत्रोद्भवश्च श्रीनिवासरावनामधेयश्च सत्यवेणी नामधेयश्च रघुवीर नामधेयश्च अश्विनी नामधेयश्च शरीर आरोग्यदास्यथं व्यापारावृद्धं गोगिनाल्लगोत्रोद्भवश्च सुरेश नामधेयश्च रोहिणी नामधेयश्च दिलीप्या नामधेयश्च जस्विक हरि आर्य नामधेयश्च आयुरारोग्येश्वर्यावृद्धं गन्धेश्वरगोत्रोद्भवश्च राजशेखरराव नामधेयश्च सीता नामधेयश्च सकलश्रेयवृद्धं श्रीमान्तः मिथुनगोत्रोद्भवश्च रामचन्द्ररावनामधेयश्च रमादेवीनामधेयश्च बद्रीनाथनामधेयश्च श्वेतानामधेयश्च सहस्रानामधेयश्च ऋत्विकनामधेयश्च सकलश्रेयवृद्धं हरिदासगोत्रोद्भवश्च पद्मचरणनामधेयश्च सुष्मितानामधेयश्च विदेशीनाम् उन्नत उद्योगस्थानस्य सिद्ध्यर्थं राजद्वारे राजमुखे यत्नीकृत सर्वकार्य सानुकूल्यता फलसिद्ध्यर्थं सकलश्रेयवृद्धं संकल्पितकार्याणां सानुकूल्यता फलसिद्ध्यर्थं श्रीमान्तः ताडिमण्डलगोत्रोद्भवश्च सुरेश नामधेयश्च रोहिणी नामधेयश्च दीप्या नामधेयश्च जस्विक हरियार्य नामधेयश्च वेङ्कटेशमनामधेयश्च शरीर आरोग्यदासिद्ध्यर्थं वेङ्कटेश्वरनुग्रहप्रसादितं बुधानाकुलगोत्रोद्भवश्च रामारावनामधेयश्च हिमबिन्दूनामधेयश्च तन्विकानामधेयश्च अनन्नामधेयश्च सकलश्रेयवृद्धं देवमहर्षिगोत्रोद्भवश्च सूर्यारावनामधेयश्च दिल्लीश्वरीनामधेयश्च विहन्नामधेयश्च सावित्रमनामधेयश्च सकलकुटुम्ब आयुरारोग्यैश्वर्यावृद्धं सकलकार्याणां सानुकूल्यता फलसिद्ध्यर्थं श्रीमान्तः कश्यपपुरुषगोत्रोद्भवश्च जयमनामधेयश्च भगीरथनामधेयश्च भव्यश्रीनामधेयश्च निरुद्धनामधेयश्च श्रीवर्धननामधेयश्च शीघ्रमेव नूतन गृह प्रवेश योग्यता सिद्ध्यर्थं पुत्राणां सकलविद्यापारङ्गता सिद्ध्यर्थं श्रीमान्तः चन्द्रबालगोत्रोद्भवश्च विजयभास्करनामधेयश्च रघुवर्मनामधेयश्च ऋतीशनामधेयश्च हर्षिनामधेयश्च सकलश्रेयवृद्धं शीघ्रमेव सत्सन्तानयोग्यता फलसिद्ध्यर्थं शरीरसम्पूर्ण आरोग्यता सिद्ध्यर्थं श्रीमान्तः शिवसगोत्रोद्भवश्च श्रीधरनामधेयश्च शैलनामधेयश्च राहुलनामधेयश्च कृष्णेनामधेयश्च सकलश्रेयवृद्धं संकल्पितकार्याणां सानुकूल्यता फलसिद्ध्यर्थं श्रीमान्तः दशवर्गगोत्रोद्भवश्च मधुसूदननामधेयश्च यादगिरीनामधेयश्च सरस्वतीनामधेयश्च पिनाकिनीनामधेयश्च भेनिशानामधेयश्च सकलश्रेयवृद्धं जनकलगोत्रोद्भवश्च अंजनी रविकुमारनामधेयश्च वीर वेङ्कटलक्ष्मीनामधेयश्च हर्षसीसाई फणीतनामधेयश्च सिद्धनामधेयश्च सकलश्रेयवृद्धं शनकुलगोत्रोद्भवश्च विजयलक्ष्मीनामधेयश्च विनयचन्द्रनामधेयश्च श्रवन्तीनामधेयश्च आश्रितानामधेयश्च वर्षितानामधेयश्च सकलश्रेयवृद्धं संकल्पितकार्याणां सानुकूल्यतावृद्धं शङ्कुबालगोत्रोद्भवश्च रामप्रसादनामधेयश्च दुर्गाप्रियदर्शनामधेयश्च लेखश्रीनामधेयश्च सकलश्रेयवृद्धं मुसुलेडगोत्रोद्भवश्च श्रीनिवासनामधेयश्च हैमावतनामधेयश्च गायत्रीनामधेयश्च ईश्वरनामधेयश्च शरीरसम्पूर्ण आरोग्यदा सिद्ध्यर्थं वैद्यानां सकलकार्याणां सफलीकृतसिद्धिद्वारा परमेश्वरनुग्रहप्रसादित्यर्थं श्रीवेङ्कटेश्वरनुग्रहप्रसादित्यर्थं उद्योगे उन्नतस्थानसिद्ध्यर्थं गणेशगोत्रोद्भवश्च संतोष कुमार गौड़ नामधेयश्च उमापद्मनामधेयश्च समीक्षानामधेयश्च पुत्राणां सकलविद्यापारङ्गता सिद्ध्यर्थं उन्नत उद्योगस्थानस्य सिद्ध्यर्थं चन्द्रलगोत्रोद्भवश्च दाक्षायणीनामधेयश्च सिद्धार्थनामधेयश्च सुप्रियानामधेयश्च सकलश्रेयवृद्धं कौण्डिन्यगोत्रोद्भवश्च धीरज कुमार गौड़ नामधेयश्च सकलश्रेयवृद्धं पशुपनेटगोत्रोद्भवश्च नागनाथनामधेयश्च विजयलक्ष्मीनामधेयश्च भव्यश्रीनामधेयश्च सहस्रीनामधेयश्च संकल्पितकार्याणां सानुकूल्यतावृद्धं वसिष्ठगोत्रोद्भवश्च जगन्नाथ साई नामधेयश्च साई प्रसन्नामधेयश्च आदित्यानामधेयश्च साई शरत्नामधेयश्च साई शरत्चरणनामधेयश्च आयुरारोग्यैश्वर्यावृद्धं श्रीवेङ्कटेश्वरनुग्रहप्रसादसिद्ध्यर्थं श्रीमान्तः पैडिबालगोत्रोद्भवश्च स्वामीनामधेयश्च ललितानामधेयश्च मणिकण्ठानामधेयश्च वीरमणीनामधेयश्च उद्योगे उन्नतस्थानसिद्ध्यर्थं अतिशीघ्रमेव उद्योगप्राप्त्यर्थं सकलश्रेयवृद्धं श्रीवेङ्कटेश्वरदेवतानुग्रहप्रसाद्यर्थं मातॄणां शरीरसम्पूर्ण आरोग्यदासिद्ध्यर्थं सकुटुम्बानां सभान्तवानां क्षेमस्थैर्य धैर्य वीर्य विजय अभय आयुरारोग्य ऐश्वर्यावृद्धं
धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मनो अभीष्टिता फलसिद्ध्यर्थं सकलकार्याणां निर्विघ्नेन परिसमाप्त प्रीत्यर्थं सत्यकाम्यार्थ फलसिद्ध्यर्थं श्री वेंकटेश्वर स्वामी देवता संपूर्ण करुणा कटाक्ष वीक्षणा फलसिद्धि द्वारा उन्नत उद्योग स्थान सिद्ध्यर्थं पुत्राणां सकल विद्या पारंगता सिद्ध्यर्थं विदेशीयान योग्यता परिसिद्ध्यर्थं शरीर संपूर्ण आरोग्यता सिद्ध्यर्थं तोलि एकादश पर्वदिर्मणि श्री वेंकटेश्वर प्रसाद्यर्थं श्री वेंकटेश्वर स्वामी देवता प्रीत्यर्थं सहस्र नामार्चन पूजाञ्च अहं करिष्ये सहस्र तुलसीदलार्चन अहं करिष्यामहे ओम रंगकलसाराधनं करिष्ये कलशं गन्धपुष्पाक्षेभ्यश्च कलशं केष्णुकण्ठे रत्नसमाश्रितः मूले तस्य ब्रह्म मध्ये मातृगणः स्मृताः गौ सागरः सर्वे सप्तद्वीपा वसुन्धरा अर्कवेदोद यजुर्वेदस्ताम वेदोच्चतरमः अङ्गैश्वरः सर्वे कलशामृतमाश्रिताः आयुधे तथापति पवित्रे परिशुद्धे कैरिण्येषु वर्तते आपो वाय संसरं विश्वा भूतान्याप प्राणापाप पश्वा अपो अन्नमाप अमृतमाप सम्राडाप विराडाप स्वराडाप छन्दाकुस्याप ज्योतिकुस्याप यजुकुस्यापः सत्यवाप सर्वा देवता आप भूतभूतराप ओम गंगे चमने च वा गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधं गुरु आयान्तु श्री वेंकटेश्वर स्वामी देवता पूजार्थं दक्षकारकाः कलशोदकेन देवं सम्प्रोक्ष्य आत्मान् च सम्प्रोक्ष्य ओम तद्ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् ओम श्री वेंकटेश्वर परब्रह्मणे नमो नमः। श्री वेंकटाचलाधीशं श्रियाध्यासितवक्षसं श्रुतचेतनमन्दारं श्रीनिवासमहं भजे निरुपमगुणसिन्धुरिच्च लक्ष्मीसमेतं निखिलनिगमवेद्यो निस्थूलो वेङ्कटेशः निजचरणसमच्चासक्तभक्तो करक्षे निवसतुर्दे स्वाङ्घ्रिं भक्तिं वितन्वन् श्रीनाञ्च जगतोऽस्य वेङ्कटपते विष्णोः परां प्रेयसीं तत्पक्षस्तननित्यवासरितां दक्षांशसम्बद्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरं श्रीस्वामिनः ध्यायामि समर्पयामि ॐ आवायामि इदं विष्णुर्विचक्रमे त्रेधानते पदं समूढमस्य भागं सुरे आयात भगवान् पुरुषस्सगणस्सैन्य श्री प्रमुखा सह देवताभिमन्युतां यक्षगणानुष्ठानगामिनीं तामयां पुण्डरीकाक्षं भगवन्तम् अम्बां विष्णुमावयामि सत्यमाह्याच्युतमनुद्धमावयामि शेषाद्रिनामयामि श्री वेङ्कटनाथः आवयामि आसनं समर्पयामि ओं प्रदद्विष्णुस्तवते वीर्याय मृगोण भीमकुचरोगरिष्टः यशरत्रकर्णेषु भवनानि सदक्षन् नवरत्नकटित हेमसिंहासनार्थं यथा भागान् पुष्पमर्पयामि त्रीणि पदापि च क्रमे विष्णुर्गोपादाभ्यः अतो धर्माणि धारयन् पादयोः पाद्यं समर्पयामि आमावासभ्यम् आमावजागन्तामतरपत्रजम हस्तयोः अर्घमर्पयामि शन्नो देवीरविश्रयान् आपो भवन्तु वेदेश्वरभेश्वरवन्दनः मुखे अनाध्याय दन्तदा वरङ्करमिं अनाध्याय विभद्धं दीर्घाय रहमन्नाथ भयासं दन्तदा वरङ्करमिं तेन मे तपन्तेन मे ज्वलन्तेन मे दितिः जिह्वा शोधनं यन्मे गर्भेदे मुखप्रक्षालनं यन्मे गर्भे वा मुखप्रक्षालनं करमिं ॐ आपोहिष्ठाम योभवस्थान पूज्येन दात्रा महेरणाय जक्षते योगसवदमोरजस्तस्य हयेन उशरीरिव मातरः तस्मारङ्गमामवो यस्यक्षया यन्वध आपो जनयधातनः तच्छुन्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं सन्नास्तद्विपदे सञ्चलुष्पदे ॐ शान्तिः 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 सहस्रशीरुषः पुरुषः सहस्राक्ष सहस्रवेद स्वभावं विश्वदा पृथ्वा अत्यधिष्ठदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतशेषेणः यदन्नेनातिरोहति एतावानस्य महिमा
अतोऽध्यायागुश्च पूरुषः पादो सविस्मभूतानि त्रिपादस्य मृदुं दिवि त्रिपाद्भवुर्भुदेत् पुरुषः पादोऽस्यः भवात्मनः विस्वन्यक्रामदो साधनासने अभि तस्मात् विराजो अधिपूरुषः स जातो अज्जरिज्जल पश्चाद्भोगमतो पुरः पुरुषञ्जातमग्रदः तेन देवा अयजन्त साध्यार्षयस्तये तस्मात् यज्ञाः सर्वहुतः यजिज्जरे छन्दांसिजिज्जरे तस्मादजायत तस्मादस्मादजायन्त ये केच भयादतः गावो हजिज्जरे तस्माच्छाद अजावयः यत्पुरुषं व्यदुः कजधा व्यकल्पयन् भङ्गिमस्य वायुरजायत नाभ्या आसीदन्तरिक्षो शीर्ष्ण्योऽभ्यो समोत्तत तद्भ्याम् भूमिर्द्विषस्तोत्रादो धलोदागम् अकल्पयन् वेदाः वेदम् ऋजुर्महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि प्रजापति यज्ञेन यज्ञवदन्त देवाः धर्माणि प्रथमान्यासन् देहनाकम् महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः सम्भोधः पृथिव्यैरसार्च विश्वकर्मणः समर्थादि तत्पुरुषस्य विश्वकर्मग्रे वेदाः वेदम् ऋजम्हान्तम् आदित्यवर्णम् तमसः परस्ताद् विद्वानमुदैः भवति नान्यपन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् परीजीनाम् पदमिच्छन्ति भेदतः यो देवेभ्यः आदपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुजम् ब्राह्मम् जनयन्दः देवाग्नेदभ्रमन् यस्वैदम् ब्राह्मण विद्यात् तस्य देवा असन्वसे लक्ष्मीश्च पत्न्योः रात्रे पार्श्वे जगातु भेषजम् अस्तुद्विपदे चञ्चदुष्पदे ॐ शान्तिः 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 श्री पद्मावती समेत वेंकटेश्वर ब्रह्मणे नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि वस्त्रम् अभिवस्त्रान् सुधनान्यर्धवदनो सुधापूयमानः अभियन्तम् अस्य यज्ञस्य सुकृतो यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यः सहजं परस्ताद् आयुष्यवत्रियं परमं जहुब्रं यज्ञोपवीतं बलमस्तो तेजः यज्ञोपवेदार्थम् अक्षतां समर्पय पुष्पं समर्पयामि ॐ गन्धद्वारान् धराधुर्यां नित्यपुष्टां ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः पुरुषोत्तमाय नमः अनिरुद्धाय नमः अथोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमः ओम श्री वेंकटेशाय नमः श्रीनिवासाय नमः लक्ष्मीपतये नमः अनामयाय नमः अमृतांशाय नमः जगत्वन्द्याय नमः गोविन्दाय नमः शाश्वताय नमः प्रभवे नमः शेषाद्रिनिलयाय नमः देवाय नमः केशवाय नमः मधुसूदनाय नमः अमृताय नमः माधवाय नमः कृष्णाय नमः हरये नमः ज्ञानपञ्जराय नमः श्रीवक्षसे नमः सर्वेशाय नमः गोपालाय नमः पुरुषोत्तमाय नमः गोपीश्वराय नमः परञ्जोषिये नमः वैकुण्ठपतये नमः अव्याय नमः सुधातनवे नमः यादवेन्द्राय नमः नित्ययौवनरूपवते नमः चतुर्वेदात्मकाय नमः विष्णवे नमः ओम अच्युताय नमः पद्मिनी प्रियाय नमः धरापतये नमः सुरापतये नमः
निर्मलाय नमः देवपूजिताय नमः चतुर्भुजाय नमः त्रिधाम्ने नमः त्रिगुणाश्रयाय नमः निर्विकल्पाय नमः निष्कलंकाय नमः निरान्तकाय नमः निरञ्जनाय नमः निराभासाय नमः सत्या तृप्ताय नमः निरुप्रदाय नमः निर्गुणाय नमः गदाधराय नमः श्राघवाणे नमः नन्दगिने नमः शङ्खधरागराय नमः अनेकमूर्ते नमः अव्यक्ताय नमः कटिहस्ताय नमः वरप्रदाय नमः अनेकात्मने नमः दीनबन्धे नमः आर्तलोकभय प्रदाय नमः आकाशराय वदनाय नमः योगहृदे नमः मन्दिराय नमः दामोदराय नमः करुणाकराय नमः जगत्पालपापघ्नाय नमः भक्तवत्सलाय नमः त्रिविक्रमाय नमः सिंधुमाराय नमः जटा मकुटशोभिताय नमः शङ्खामध्योल्ल संयुधाय नमः किङ्काणाढ्य काकरणकरण्डकाय नमः नीलमेघश्याम नयनाय नमः बिल्वपत्रार्चिताय नमः जगद्व्यापिने नमः जगत्कार्ये नमः जगत्साक्षिणे नमः जगत्पते नमः सिन्धुदार्थप्रदायकाय नमः विष्णवे नमः दाशाधाय नमः दशरूपपदे नमः देवकीनन्दाय नमः शौर्ये नमः हरिग्रीवाय नमः जनार्दनाय नमः कन्याश्रवण त्रैराव्याय नमः पीताम्बरधराय नमः अनघाय नमः वनमाल्ये नमः पद्मनाभाय नमः मृगाय हस्ताय नमः आश्वारूढाय नमः खड्गधारिणे नमः जनार्दनार्दन समुद्रगाय नमः घनसारा हनन्मयाय नमः कस्तूरिलोकोज्ज्वलाय नमः सच्चिदानन्दरूपाय नमः जगन्मङ्गलादायकाय नमः यज्ञरूपाय नमः यज्ञभोक्ते नमः चिन्मयाय नमः परमेश्वराय नमः परमार्थप्रदाय नमः शान्ताय नमः श्रीमते नमः दोर्दण्डविक्रमाय नमः परब्रह्मणे नमः श्रीभृवे नमः जगदीश्वराय नमः श्रीवेङ्कटेश्वरस्वामिने नमः ओम कृष्णाय नमः कमलनाथाय नमः वासुदेवाय नमः सनातनाय नमः वासुदेवात्मने नमः विष्णु अथा विश्वं विश्वं विष्णु अथा सहस्रनामार्चना पूजां च करिष्ये ओम विष्णवे नमः विष्णवे नमः वशस्काराय नमः भूतभव्यप्रदे नमः प्रभवे नमः भूतप्रदे नमः भूतप्रदे नमः भावाय नमः भूतात्मने नमः भूतभावनाय नमः भूतात्मने नमः परमात्मने नमः मुक्तानां परमागते नमः अव्याय नमः पुरुषाय नमः साक्षिणे नमः क्षत्रज्ञाय नमः अक्षराय नमः योगाय नमः योगविदानेत्रे नमः प्रधानपुरुषेश्वराय नमः नारसिंहप्रजे नमः श्रीमते नमः केशवाय नमः पुरुषोत्तमाय नमः सर्वाय नमः शर्वाय नमः शिवाय नमः स्थाणवे नमः बोधादये नमः निधये नमः अव्याय नमः संभवाय नमः भावनाय नमः भक्ते नमः प्रभवाय नमः विष्णवे नमः प्रभवे नमः ईश्वराय नमः स्वयंभवे नमः संभवे नमः आदित्याय नमः आदित्याय नमः अनापुष्कराय नमः महोस्वराय नमः अनाधे निधनाय नमः धात्रे नमः विधात्रे नमः धारुत्राय नमः अप्रमेयाय नमः ऋषिकेशाय नमः पद्मनाभाय नमः अमरप्रभाय नमः विश्वकर्मणे नमः मनवे नमः स्रष्टे नमः सविष्ठराय नमः स्थविराय नमः ध्रुवाय नमः अग्राय नमः अग्राह्याय नमः शाश्वताय नमः कृष्णाय नमः लोहिताक्षाय नमः प्रदार्थनाय नमः प्रभूताय नमः कृदाघातकथाय नमः पवित्राय नमः परस्मै नमः मंगलाय नमः ईशानाय नमः प्राणदाय नमः प्राणाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः प्रजापते नमः हिरण्यगर्भाय नमः भूगर्भाय नमः माधवाय नमः मधुधनाय नमः त्रिविक्रमाय नमः विक्रमाय नमः धन्विने नमः मेधाविने नमः विक्रमाय नमः क्रमाय नमः अनुत्तमाय नमः दुरादर्शाय नमः कृतज्ञानाय नमः प्रतापे नमः आत्मदे नमः सुरेश्वराय नमः
శరణాయనువం శర్మరేధేనువం విశ్వరేధేనువం ప్రజాభవానువం ప్రజాభానువం అగ్నేయనువం సంవత్సరాయనువం వ్యాళాయనువం ప్రత్యాయాయనువం ఆధర్వాదర్శనాయనువం అజాయనువం సర్వేశ్వరాయనువం సిద్ధిదాయనువం సిద్ధేశ్వరాయనువం సర్వాదేనువం అచ్యుతాయనువం అచ్యుతాయనువం వృషాకపియనువం అమేయాత్మేనువం సర్వయోగ వినుసృతాయనువం వసవేనువం వసవినేనువం సత్యాయనువం సమాత్మేనువం సంవిధాయనువం సమానాయనువం అమోఘాయనువం పుండరీకాయనువం పుండరీకాక్షాయనువం వృషాకర్మణేనువం వృషాకృతయేనువం రుద్రాయనువం బహుద్రేణువం బహుశరసేనువం బహురూపభ్రవేణువం విశ్వయోనియనువం చతుస్రవసేనువం అమృతాయనువం శాశ్వతానస్థానాయనువం వరారుహాయనువం భావనేనువం విశ్వక్షేనాయనువం జనార్దనాయనువం వేదాయనువం వేదవిదేనువం వేదవ్యానువం అవ్యాంగానువం వేదాంగానువం వేదేనువం అవ్యానువం లోకాధ్యక్షానువం సురాధ్యక్షానువం ధర్మాధ్యక్షానువం ప్రదామాయనువం చతురాత్మేనువం చతుర్వ్యూహాయనువం చతుర్దంష్టాయనువం చతుర్భుజాయనువం భ్రాజిష్టవేనువం భోజనాయనువం భోక్తేనువం సహిష్ణువేనువం జగదాయానువం అనఘానువం విజయానువం జైత్రేనువం విశ్వయోనియనువం పునర్స్వనేనువం ఓం రూపేంద్రానువం వామనాయనువం ప్రాంతవేనువం అమోఘనాయనువం శుచేయన్నమోం శుచేనవం ఓం మూర్తితానువం అతీంద్రానువం సంగ్రానువం సర్గాయనువం హృతాత్మేనువం నియమాయనువం యమాయనువం వేద్యాయనవం వైద్యాయనవం సదాయోనిర్వం వీరఘ్నేర్వం మాధవాయనువం మాధవేనువం అతీంద్రియానువం మహామాయానువం మహోత్సాయనువం మహాబలాయనువం మహాబుద్ధ్యేనువం మహావీర్యానువం మహాశక్తేనువం మహాచ్యుతేనువం హరిద్దేశువం శ్రీమతేనువం అమేయాత్మేనువం మహాధృతేనువం మహేశ్వాసానువం మహేభక్తేనువం శ్రీనివాసానువం సదాంగతేనువం అరుద్ధానువం సురాందానువం గోవిందానువం గోవిదాంపదేనువం మరేజేనువం దమనానువం హంసానువం సుపర్ణానువం భుజగోత్మానువం హిరణ్యనాభానువం సుపదేనువం పద్మనాభానువం ప్రజాపదేనువం ఆమృతానువం సర్వాశ్రయేనువం సర్వదృశేనువం సింహాసనానువం సంధాత్రేనువం సంధిమదేనువం స్థిరానువం అజానువం దుర్దక్షానువం శాస్త్రానువం విశ్రుతాత్మేనువం సురావిఘ్నేనువం గురవేనువం ఆ సత్యాయనువం సత్యపరాక్రమాయనువం నిమిషాయనువం నిమిషాయనువం అనిమిషాయనువం స్వగ్రీనువం ఆరణ్యనువం అగ్రణ్యనువం గ్రామణ్యనువం అక్షానువం సహస్రయనువం ఆవర్తనానువం నివృతాత్మేనువం సంవృతానువం సమవర్ధనానువం అసంవర్ధకానువం అవహనీయనువం అల్లాయనువం ధరణిధరాయనువం సుప్రసదాయనువం ప్రసన్నాత్మేనువం విశ్వజయనువం విభవేనువం సాధవేనువం జహ్నవేనువం నారాయణానువం నారాయణవం అసంఖ్యాయనువం అప్రమేయాత్మనువం విశిష్టాయనువం శిష్టకృతేనువం సుధేనువం సిద్ధార్థాయనువం సిద్ధిసంకల్పాయనువం సిద్ధిమతేనవం సిద్ధిమతేనవం సిద్ధానువం సిద్ధానువం వృషావేనువం వృషభాయనువం విష్ణవేనువం వృషాపర్వాణాయనువం వృషోధరాయనువం వర్ధమానాయనువం వర్ధనాయనువం యుక్తాయనువం సుధిసాగరాయనువం భుజగాయ సుభుజాయనువం దుగ్ధాయనువం భాగ్యేనువం మహేంద్రాయనువం వసువేనువం నైకరూపాన్ భద్రూపాయనువం సుభిష్టాయనువం ప్రకాశాత్మనో వసువేనువం ప్రకాశాత్మనో ప్రతాపాయనువం బుద్ధాయనువం స్పష్టాక్షరాయనువం మంత్రాయనువం చంద్రాంశవేనువం భాస్కరద్యుతేనువం అమృతానువేనువం భానువేనువం శశబిందవేనువం సురేశ్వరానువం ఔషధేయానువం జగత్సరేనువం సత్యధర్మరాక్రానువం భూతభవ్యభద్రానువం పవనాయనువం పావనాయనువం అనలాయనువం కామాగ్నేనువం కామహృదేనువం కాంతాయనువం కామాయనువం కామప్రదాయనువం యుగాధికృతేనువం యుగావర్తనాయనువం నైకమాయానువం మహాశాయానువం అదృశ్యానువం వ్యక్తరూపాయనువం
महदृदेनवम् आनन्दजयतेनवम् इष्टानवम् अविष्टानवम् शिष्टेष्टानवम् शिखण्डिनेनवम् नौशानवम् वृषावेनवम् क्रोधघ्नेनवम् क्रोधकृतेनवम् विश्वबाहुवेनवम् महेन्द्रानवम् हृदानवम् प्राणदानवम् प्राणानवम् प्राणदानवम् दासानवम् ओम अपानवम् अधिष्ठानवम् अप्रमत्तानवम् प्रतिष्ठितानवम् स्कन्धानवम् स्कन्धारायणवम् दुर्यायनवम् वरदानवम् वायुवानवम् वासुदेवानवम् बृहद्भानवम् आदिदेवानवम् पुरन्दरानवम् अशोकानवम् तारणायनवम् तारायणवम् सूरायनवम् सौर्यानवम् ज्ञानेश्वरायनवम् अनुकूलायनवम् सदावर्तनायनवम् पत्नेनवम् पत्निभेक्षानवम् पद्मनाभायनवम् अरविन्दाक्षानवम् पद्मगर्भानवम् शरीरहृदयनवम् महर्धेनवम् बुद्धायनवम् वृद्धात्मनेनवम् मोक्षानवम् मोक्षगरुध्वजानवम् अतुलानवम् शरभायनवम् भीमायनवम् समग्रायनवम् समग्रायनवम् अविशानवम् सर्वलक्षणलक्षण्यानवम् लक्ष्मीवदेनवम् लक्ष्मीवदेनवम् समिद्रञ्जनायनवम् ओम् अक्षरानवम् रोहितानवम् मार्गानवम् हेतवेनवम् दामोदरानवम् सहायनवम् महेदरायनवम् महाभागानवम् वेगवतेनवम् अमिताशनायनवम् उद्भवायनवम् क्षोभायनवम् देवायनवम् श्रीगर्भायनवम् परमेश्वरायनवम् करणायनवम् कारणायनवम् कर्तेनवम् विकर्तेनवम् गहनायनवम् गुहायनवम् व्यवसायनवम् व्यवस्थायनवम् व्यवस्थानायनवम् संस्थानायनवम् स्थानायनवम् प्रभवायनवम् परर्भिनवम् परमस्पृष्टायनवम् तुष्टायनवम् मुक्षायनवम् स्वभक्षणेनवम् रामायनवम् विरामायनवम् विरजायनवम् मार्गायनवम् नेयायनवम् नयायनवम् अनायनवम् वीरायनवम् शक्तिमदां श्रेष्ठायनवम् धर्मायनवम् धर्मयुक्तायनवम् पुरुषोत्तमायनवम् वायुप्राणायनवम् प्राणदायनवम् प्रणवायनवम् पृथिव्यायनवम् हिरण्यगर्भायनवम् सत्यघ्नायनवम् व्याप्तायनवम् वायुवेनवम् अदक्षिणायनवम् सुदर्शनायनवम् सुदर्शनायनवम् कालायनवम् परमेश्वरायनवम् परिग्रहायनवम् उग्रायनवम् संवत्सरायनवम् दक्षायनवम् विश्रामायनवम् दक्षिणायनवम् विस्तारायनवम् स्थावरस्तरायनवम् प्रमाणायनवम् बीजायनवम् अव्यायनवम् अर्धानायनवम् अनर्धायनवम् महाकोशायनवम् महाभागायनवम् महाधनायनवम् अनिर्विणायनवम् सविष्ठायनवम् अभवेयनवम् धर्मयूपायनवम् महामगायनवम् नक्षत्रेणायनवम् नक्षत्रेणैनवम् क्षमायनवम् क्षमायनवम् समीहरायनवम् यज्ञरूपाय यज्ञायनवम् यज्ञायनवम् हेमज्ञानवम् कृतवेनवम् सत्रायनवम् सतांगिदेनवम् सर्वदृष्टेनवम् युक्तात्मनः सर्वज्ञानायनवम् ज्ञानमुत्तमायनवम् सुमृतायनवम् सुमुखायनवम् सूक्ष्मायनवम् सुघोषायनवम् सुखदायनवम् हृदयनवम् मनोहरायनवम् चितक्रोधायनवम् वीरभावेनवम् विदारणयनवम् स्वाभनेनवम् विदारणयनवम् व्यापिनेनवम् नैकात्मनेनवम् नैकहृदयनवम् वत्सरायनवम् वत्सरायनवम् वत्सरेनवम् रत्नगर्भेनवम् धरेश्वरायनवम् धर्मगृहेनवम् धर्मगृहेनवम् धर्मेदानवम् सदेनवम् अस्तेनवम् क्षरायनवम् अक्षरायनवम् अविज्ञात्रेनवम् सहस्रासुरेनवम् विधात्रेनवम् कृतलक्षणायनवम् कवचरेणवम् समस्पस्तायनवम् सिंहायनवम् बोधमहेश्वरायनवम् आयदेवान् महादेवायनवम् देवेशायनवम् देवदेनवम् गोपदेनवम् गोप्तेनवम् ज्ञानगम्यायनवम् पुरातनायनवम् वीरभूतदेनवम् भक्तेनवम् कवीन्द्रायनवम् भूरिक्षणायनवम् सोमपुरापायनवम् गुणामृतामृतापायनवम् सोमायनवम् पुरुषदेनवम् पुरुषोत्तमायनवम् विनयायनवम् जयायनवम् सत्यान्धायनवम् दाशायनवम् साधयामदेनवम् जीवायनवम् वेदाकर्षणवम् मुकुन्दायनवम् अमितुक्रायनवम् अम्भादिनवम् अनन्तायनवम् महोदशान्तकायनवम् अन्तकायनवम् अजायनवम् महार्षायनवम् हर्षायनवम् हर्षायनवम् स्वभावायनवम् यदामित्रायनवम् प्रमोदायनवम् आनन्दायनवम् नन्दनायनवम् नन्दायनवम् सत्यधर्मिणेनवम् त्रिविक्रमायनवम् महर्षणम् कपिलाचार्यनवम् कृताज्ञानवम् मेदिनीपतियनवम् त्रिपदाक्षायनवम् त्रिदाक्षायनवम् महाशृङ्गायनवम् कृतान्तकृतेनवम् महावरायनवम् गोविन्दायनवम् शिशेनवम् कनकाञ्जनवम् कुख्यानवम् गभीरायनवम् गहनायनवम् गुप्तायनवम् चक्रधारणवम् वेधेनवम् स्वाङ्गायनवम् अजितायनवम् कृष्णायनवम् दृढायनवम् सङ्कर्षाकृतायनवम् वरुणायनवम् वरुणायनवम् वृक्षायनवम् वृक्षराक्षायनवम् महादेनवम् भगवदेनवम् भवग्नेनवम् आनन्देनवम् नन्दिनेनवम् वनमानेनवम् हलायुधानवम् आदित्यानवम् द्विराजनवम् द्विराजनवम् वैष्णवेनवम् गसत्तमानवम् सुधन्वानेनवम् खण्डवर्षणेनवम् दारुणायनवम् द्रविणप्रदायनवम् हृदयनवम् सर्वहृदयानवम् वाचस्पदेनवम् अयोध्याम् प्रसामनेनवम् सामगानवम् सामघ्नेनवम् निर्वाणवम्
भेजानुवं भेजेनुवं संज्ञानुवं क्षमानुवं शान्तानुवं निष्ठानुवं शान्तिनुवं परायणुवं शुभांगानुवं शान्तमनानुवं षष्ठनुवं कुमुदानुवं कुबलेशानुवं गोविदानुवं गोवदेनुवं गोप्त्यानुवं वृषभाक्षानुवं वृषप्रियानुवं अधिपत्यनुवं निवृत्तात्मनुवं साक्षासं क्षत्यानुवं क्षयभृत्यानुवं श्रीवत्सा श्रीवत्सोक्षसेनुवं श्रीनिवासानुवं श्रीपतेनुवं श्रीपदाम्बरानुवं श्रीदानुवं श्रीशानुवं श्रीनिवासानुवं श्रीधेनुवं विश्रीभानुवं श्रीधरानुवं श्रीकरानुवं श्रीधेनुवं श्रीमदेनुवं लोकत्रयाशानुवं स्वक्षानुवं स्वङ्गानुवं सतानन्दानुवं नान्दयनुवं ज्योतिर्गणेश्वरानुवं विदात्नेनुवं विधेयात्नेनुवं सत्कीर्तनानुवं सिंहासनसनानुवं बुद्धिर्नानुवं सर्वदक्षानुवं अनीशानुवं शाश्वतस्थिरानुवं भोजेनुवं भोजनानुवं बोधेनुवं बोधयेनुवं भुशोकानुवं शोकनानुवं अर्चितात्मेनुवं अर्चितानुवं कुम्भानुवं विशुद्धात्मेनुवं विशुद्धानुवं अपृदानुवं प्रद्युम्नानुवं विक्रानुवं कारणखेनुवं कावीरानुवं निरावीरानुवं सौर्यनुवं सुरायुधानुवं त्रिलोकात्मेनुवं त्रिलोकेशानुवं केशवानु केशग्नेनु हरयनु कामदेवानु कामवारानु कामेनु कान्तानुवं प्रदागमनदेशेनुवं विष्णवेनुवं वीरानुवं अनन्तानुवं धनञ्जयनुवं ब्रह्मण्यानुवं ब्रह्मविद्यानुवं ब्रह्मणेनुवं ब्रह्मविद्यानुवं ब्रह्मदेनुवं ब्रह्मणानुवं ब्रह्मणेनुवं ब्रह्मज्ञानानुवं ब्रह्मप्रयानुवं ब्रह्ममहाक्रमानुवं महाकर्मण महादेशं महारगानुवं महाकृतवेनुवं महायज्ञानुवं महायज्ञानुवं महाविषयानुवं सभयानु सूत्रप्रियान् सवप्रियानुवं स्तोत्रयायुवं स्तोत्रयासुतयनुवं स्तोत्रेनुवं शरणप्रियानुवं पूर्णायनुवं पूर्णदेनुवं पुण्यानुवं पुण्यकृतेनुवं अनवायुवं मनोजवानुवं तीर्थानुवं वसुरेतानुवं वसुप्रदानुवं वासुदेवानुवं वसवेनुवं विषयानुवं सत्येन सत्यानुवं सत्तानुसत्पुरानुवं सत्त्वसत्पुरानुवं स्वरवेनानुवं यदुश्रेष्ठानुवं सन्निवासानुवं भूतान् सुयामानुवं भूतावासानुवं वासुदेवायुवं सर्वाग्रयानुवं दर्भग्नेनुवं दर्पदानुवं तृप्तानुवं दर्पदानुवं तापरायुधानुवं विश्वमूर्तिर्वं महामूर्तिर्दीप्तमूर्तिर्वं मूर्तिर्वं अनेकमूर्तिर्वं अव्यक्तानुवं शतमूर्तिर्वं शतानुवं एकस्मिन्वं तवानुवं एकायानुवं कस्मिन्वं यस्मिन्वं तस्मिन्वं तदानुवं लोकबन्धनुवं लोकनाथनुवं माधवानुवं भगवत्रानुवं सद्गुरुवन्नानुवं हेमाङ्गानुवं वराङ्गानुवं वीराग्नाय विष्मानुवं सुमुन्यानुवं प्रोदाग्नेनुवं आदरानुवं धरानुवं अमानुवं मादानुवं मादानुवं लोकस्वानुवं जोगानुवं सुमेधानुवं मेधानुवं सत्यनानुवं धन्यानुवं सत्यमेधानुवं धरानुवं एकपादमेवं समावर्त्येवं अनुवर्त्यात्मनेवं दुर्जायायनुवं दुर्विक्रमान् दुर्लभान् दुर्गानुवं दुराभासान् दुराघ्नेनुवं शुभाङ्गानुवं शुभाङ्गानुवं लोकधारङ्गान् सुतन्तुमेवं संतन्तुवर्धनान् इन्द्रकर्मेण महाकर्मेण कृतकर्मेण कृतयामेव उद्भवानुवं सुन्दरान् सुन्दरान् रत्नमार्भानुवं सुरोचनानुवं अर्कानुवं वाजसेनुवं शृङ्गणेनुवं जयन्तेनुवं सर्वज्ञानुवं सर्वज्ञ सुवर्णबिन्दुवेनुवं अक्षोभ्यानुवं सर्ववाजिषेनुवं महाहरदायुवं महाकर्तानुवं महाभूतायुवं महानिधेनुवं कुमुदायुवं कुन्दरायुवं कुन्दायुवं वर्जन्यानुवं वर्जन्याभावनायुवं अल्यानुवं अमृताशानुवं अमृतविषयानुवं सर्वज्ञानुवं सर्वदुःखानुवं सुलभायुवं सुहृदायुवं सिद्धायुवं सिद्धियानुवं सिद्धापनायुवं जगदानुवं दोदुं भूदुं बलानुवं शास्त्रदानुवं चाणुरासनेनुवं सहस्रादिनुवं सदीपायुवं सदेवानुवं सद्वानानुवं मूर्तिनुवं अनघायुवं अचिन्त्यानुवं भयकृतेनुवं भयनाहिनुवं अनवेनुवं बृहदेनुवं सुहृदायनुवं चोलायुवं बृहदेनुवं निपुणायुवं महादेनुवं द्रुतायुवं सद्रुतायुवं स्वास्वास्वास्वायुवं प्राग्वंशानुवं विषवभ्रानुवं भागवतेनुवं कल्याणुवं योगिनेनुवं योगीशानुवं कामदानुवं आश्रमानुवं क्षमानुवं सुवर्णानुवं वायुवानुवं धनुधरानुवं धनुर्वेदान् दण्डानुवं दमलेनुवं धनादानुवं परायदानुवं सर्वानुवं नियन्त्रयनुवं आनयानुवं अमयानुवं सत्त्वानुवं सात्विकानुवं सत्यानुवं सत्यधर्मानुवं अभिर्यानुवं प्रियार्हानुवं आरानुवं प्रियकृतेनुवं प्रतिबद्धनानुवं व्यायुतेनुवं ज्योतिषेनुवं हृदयानुवं हतहृदयानुवं विद्वेनुवं विभवेनुवं रव्यानुवं विलोचनानुवं सूर्यानुवं सवित्रेन्महावं सवित्रेनुवं रविलोचनानुवं अनन्तानुभूतव्यानुवं भोक्तेनुवं सुखदानुवं नैकदानुवं आग्राजानुवं अनिर्वणान् सदाभिषयानुवं लोकेष्टानुवं अद्भुतानुवं सनातनान् सनातनकपिलानुवं कपिलानुवं कव्यक्तानुवं श्रुतान् सुदुर्गानुवं
स्वस्ति दक्षिणान्वं स्वस्ति भूयान्वं स्वस्ति दक्षिणान्वं रुद्रान्वं पुण्यन्वं चित्रेन्वं विक्रमणेन्वं मुचितान्वं शब्दान्वं शब्दान्वं श्रीरान्वं सर्वनिकारणं अक्रूरान्वं वेषान् दक्षिणान्वं क्षमिरां परायन्वं विद्वत्तान्वं वेदभयान्वं निरसिकृतान्वं उत्तान्वं दृष्टेन्वं पुण्यायन्वं दुःस्वप्नायान्वं वेरघ्नेन्वं रक्षणान्वं संतानं जीवानं परिवसानं रूपानं सिद्धानं त्रियान्वं जगमनिवं भयासनं सिद्धस्नानं गौरानं वैद्यानं विषान्वं विषान्वं नाथेनेन भूमेन्वं भवेन भुवावेन्वं लक्ष्मीपतेन्वं शिवरान्वं रुद्रान्विदानो जननायन्वं जनात्मनेन्वं भेमायन्वं भेमरक्राम आधारेण धात्रेण कृष्णायन्वं प्रजागणान्वं उद्भगान् सत्वरायन् प्राणदान् प्राणयानं प्राणहृदयानं प्राणजीवनानं तत्त्वानं तत्त्वहृदयानं जन्मायकात्मनं जन्मरुचिरादयानं भूर्भुवस्सुतानं तारायनं सवित्रायनं जतुरेनं गृहापिता प्रविदानं यज्ञानं यज्ञपदेनं यज्ञानं यज्ञवाहनं यज्ञउदयनं यज्ञउदयनं यज्ञानं यज्ञभुजानं यज्ञसाधनं यज्ञान्तर्हृदयनं यज्ञमुख्यानं अन्नदायनं आत्मयोनं स्वयं जातानं वैखानसायनं सामगानवं देवकेन्द्रानुष्ठानवं श्रीनिशानवं पावनाशानवं देवकेन्द्रवं नन्दिकेन्द्रं चक्रेन्द्रं साधारणं गदाधरानवं रदाङ्गपणेन्द्रवं अक्षोभ्यानं सर्वप्रणादं श्रीमन्नारायणानवं ओं श्रीमन्नारायण जगद्धाधारवं श्रीलक्ष्मीनाथानवं सोमप्रदानवं इति विष्णुअष्टोत्तरशतनामावळि सहस्राष्टोत्तरनाम समाप्तः प्रथमोऽध्याय समाप्तः మళ్ళీ ఒకసారి 3 సార్లు చేద్దామంటే 3 సార్లు కదా 3 సార్లు చేద్దామంటారా కొబ్బరి కొడతారా అథాయిమే ధూపాసుర్వినో దివ్యధూపావాసః పూతా బ్రహ్మ పవిత్రేణ పూతా సూర్యస్య రశ్మి దశాంగం గుగుళోపేత సుగంధం చ మనోహరం ధూపం దేవేశ భక్తాన్ ధూపాగ్రహామి సాధ్యం ద్రవక్త సంసిక్తం హరిణా యోజిత ప్రియం గృహాణ మంగళం దీపం त्रैलोक्यं तिमिरावः उदीप्यस्व जातवेदोपघ्नन्यतममपसोकश्च मह्यमावहति वनिञ्च दिशो दश ज्वालाभेरे दीपं दर्शयामि दो दीपान्तरशुद्धाप्यामि नमस्करोमि మూడు కొబ్బరికాయలు కావాలండి రెండు కొడదాం తర్వాత అట్లా పెట్టండి పొడి మీద లాస్ట్లో పళ్ళున అది నైవేద్యం ఒకటే అనుకున్నారా మీరు మూడేసి మూడు పైన చేస్తే तुलसी वेंकटनिवासाय श्रीनिवासाय मंगलम गोपेन्द्राय महानीयगुणात्मने सर्वतोमुदाय सार्वभौमाय मंगलम वेदांतवेद्याय वेदस्यामरमुक्ते पुंसां मोहनरूपाय पुण्यश्लोकाय मंगलम एडगंडवाड वेंकटरमण गोविंद गोविंद अथा द्वितीयोऽध्याय प्रारंभः ओम विष्णुर्वं विष्णुर्वं विष्णारायणं भूतभृर्वं प्रभवेर्वं भूतभृर्वं भूतभृर्वं भवानवं बोधात्मनं बोधवानवं बोधात्मनं परमात्मनं मुक्तानां परमगतिर्वं अव्यायवं पुरुषानं साक्षिणं क्षेत्रज्ञानवं साक्षरायवं योगायवं विदा योग विना विदानेत्रैवं ददानुर्यस्नानाभिमभेर्वं श्रीमतेर्वं केशवानवं पुरुषोत्तमानं सर्वाणं सर्वाणवं शिवायवं स्थानवेर्वं भूता बोधादेर्वं स्थनिधेर्वं अव्यायवं संभावायवं भवायवं भर्तेर्वं प्रभायवं प्रभैर्वं ईश्वरायवं शम्भवेर्वं शम्भवेर्वादित्यायवं कुशराक्षायवं महास्वायवं अनादेर्वं धात्रेण धात्रेण धातुतायवं
अप्रमेयं ऋषिकेशां पुत्रनाभागं अप्रा अमरप्रभेर्वं विश्वकर्मेर्वं मनवेर्वं दृष्टेर्वं सविष्टार्वं स्थविरायवं ध्रुवायवं अग्रायवं शाश्वतायवं कृष्णायवं लोहिताक्षायवं श्रद्धायवं प्रबोधायवं त्रिकोधाब्धायवं पवित्रायवं सरस्मेर्वं मंगलायवं ईशानायवं प्राणायवं प्रेष्ठायवं श्रेष्ठायवं प्रजापतियं हिरण्यगर्भायवं भूगर्भायवं माधवायवं वसुधायवं मधुसूदनायवं माधवायवं माधवायवं वसुधायवं माधवायवं माधवायवं यथांगेनं श्रेष्ठांगेन प्रजापतिं हिरण्यगर्भं भूगर्भायवं माधवायवं मधुसूदनां विक्रमं धन्विनेर्वं मेधाविनं विक्रमाक्रमायवं तमायवं दुराशयावं प्रदज्ञायवं प्रदयेनवं आत्मवतेनवं सुरेश्वरवं शरणेनवं शरणेन विसरेनवं प्रजापतिनवं अहैवं संवत्सरायवं व्यायानवं प्रत्यायवं सर्वदर्शनायवं अजायनवं सर्वेश्वरायवं सिद्धायवं सिद्धयेनवं सर्वादयेनवं अच्युतायनवं प्रशाग्नेनवं अमितायनवं सर्वयोगदायनवं वसवेनवं वसवेनवं सत्यायनवं समात्रेण संविधानवं समायनवं अमोघायनवं पुण्डरीकाक्षायं पुरुषाकर्मणेन पुरुषाकृतेनवं वरुधायनवं वरुणेनवं बभ्रवेनवं विश्वयोनिनवं श्रुतिस्रवदेनवं अमृतायनवं भ्राशुदायनवं परारुभायनवं भोभातभावनेनवं विश्वक्षेणं जनार्दनायनवं वेदायनवं वेदेनवं अभ्यङ्गायनवं वेदाङ्गायनवं वेदवेनवं कर्व्यायनवं लोकाध्यक्षायनवं धनाध्यक्षायनवं धर्माध्यक्षायनं प्रदाकृतेनवं चतुरात्मेनवं चतुर्विहारवं चतुर्दष्टायनवं चतुर्भुजायनवं भ्रायिष्वेन भोजनायनवं भोक्तेनवं सहिष्णुवेनवं जगदायनवं नघायनवं विजयायनवं जयत्रेनवं विश्वयोनवं पुनः उपेन्द्रायनवं वामनायनवं रामदेवेनवं मोघायनवं जगेनवं उदितायनवं अतीन्द्रायनवं संग्रहायनवं दुर्गायनवं दुरात्मेनवं नियमायनवं वैद्यायनवं वैद्यायनवं सदायुनेन विराग्नेन माधवायनवं मधुरेनवं अतीन्द्रायनवं महामायनवं महत्तायनवं महाभयानवं महाबुद्ध्येन महावीर्यानवं महाविद्येनवं महाकृतेनवं आरुदेशेनवं श्रीमदेनवं अमयात्मेनवं महाकृतेनवं महेश्वरायनवं महेवतेनवं श्रीदुवादायनवं सदांगदेनवं अनुदानवं सुरांगदेनवं सुरानन्दायनवं गोविन्दायनवं गोविन्दामयमरीचायनवं सामधायनवं हंसायनवं बुधवन्दायनवं भुजवत्मरञ्जनाभायनवं सुतभायनवं पद्मनाभायनवं प्रजापतिनवं अमृतायनवं सर्वदृशेनवं सिंहादायनवं सन्धात्रेनवं सन्धिवादेनवं स्थिरायनवं अजायनवं धर्मर्षायनवं शास्त्रेनवं सुधात्मेन सुराज्ञानवं गुरुवेनवं गुरुदमायनवं धाम्नेन सत्यायनवं सत्यपराक्रमं निशायनवं अमितायनवं नृषसंगिरवं वासुदेवं उदायनवं अग्रण्यनं ग्रामीण्यनं नेयानं नेत्रयनं समेयानं सहस्रमूर्त्यनं स्वात्मेनवं सहस्राक्षं सहस्रदेवं अवर्तनानं रुद्रात्मेनं समृदायनवं महत्समृद्धानवं आवसनेयनं वन्दायनवं धरणिधरायनवं सप्तदायनवं प्रसन्नात्मनवं विश्वाद्रुदेवं विश्वहरेनवं विश्वसत्कदेव सत्कदायनवं साधवेनं जह्नवेनं नारायणवं सदिज्ञानं ब्रह्मात्मनवं विशिष्टायनवं श्रीशुक्रेनवं सुजयनवं सिद्धार्थायनवं सिद्धसंकल्पायनवं सिद्धिदायनवं सिद्धदादायनवं वृषायनवं वृषाभावायनवं विष्णवेनवं वृषभर्वायनवं वृषोधरायनवं वर्धनायनवं वर्धमानायनवं वित्तायनवं सुधायनवं सुजायनवं सुत्रायनवं वाग्यं महेन्द्रायनवं वसुदायनवं वसुवेनवं रैकुरूपायनवं वसुदेवं श्रीष्ठायनवं प्रकाशात्मनवं वैद्यायनवं प्रकाशात्मनवं प्रतापयनवं बुद्धायनवं भ्रष्टाक्षरनवं मन्त्रायनवं चन्द्रांशुवेनवं माधुर्येनवं अमृताश्वेनवं भूमानवेनवं श्रीविन्दवं सुरेश्वरायनवं अभिषेकायनवं जगदेवं सत्यधर्मराक्रमं भूतभौल्या भवनादायनं पावरायनवं अमृतायनवं आनन्दायनवं कामाग्नेनवं कामकृतेनवं कान्दायनवं कामायनवं कामप्रदायनवं विगारुक्तेनवं विगावर्तायनवं नैगमायनवं महाभाषेनवं अदृश्यायनवं व्यक्तरूपायनवं सहजितेनवं अनन्ताजितेनवं विशिष्टायनवं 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 शिखण्डेनवं लघुदेनवं गुरुदायनवं गुरुदग्नेनवं गुरुदेनवं विश्वहामेनवं महेन्द्रायनवं प्रदेदायनवं प्राणदायनवं प्राणदायनवं दासवानुजायनवं दासवानुजायनवं अपानुदेनवं अधिष्ठायनवं अप्रमत्तायनवं प्रेष्ठायनवं स्कन्धायनवं स्कन्धर्यायनवं दुर्यायनवं वदायनवं वायुवानायनवं वासुदेवायनवं प्रोद्भावायनवं आदिवायनवं पुरन्द्रायनवं आयुपायनवं धर्मरूपमहामखायनवं नक्षत्रेण वैकुण्ठधामदायनवं वैकुण्ठां पुरुषोत्तमं प्राणायां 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 प्रणोदेवं हिरण्यगर्भां मृदुघ्नायनवं व्याप्तायनवं वायुवेनवं अदोक्षायनवं वृदावेनवं सुदर्शनायनवं कानायनवं महाभागं महाधरणवं अनिर्विनायनं सविष्टायनवं सर्वगुणायनवं महामखायनवं
नक्षत्रेणवं नक्षत्रेणवं क्षमाणवं क्षमाणवं समीराणवं वेग्निजानवं महज्ञानवं कृतवेन सतानवं सदांगदेवं सर्वदृशेणवं विद्यात्मन सर्वज्ञानवं ज्ञानोत्तमाय सुदानवं सुमगायवं सूक्ष्मायवं सुकोशायवं सुगदायवं सुहृदयवं मनोहरायवं जितक्रोधायवं वीरभागेनवं विदानायवं स्वाभयनवं स्वाभयनवं व्यापनेनवं नायकात्मेनवं नायकाकर्मूर्तेनवं वत्सरायनवं वत्सरायनवं वत्सिनेनवं रत्नगर्भायनवं धनेश्वरायनवं धर्मकृतेनवं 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 क्षरायनवं क्षरायनवं अविग्रहात्रेनवं सहस्रात्रेनवं विधात्रेनवं कृतनायनवं गवित्रेनवं सत्यस्तायनवं सिंहासनवं भवन्महेशानवं आदेवान महादेवान देवेशानवं देवदेनवं पुत्रायनवं गोमदेनवं गोप्तेनवं ज्ञानगम्यानवं भ्रातायनवं श्रीरहुदेनवं देनवं कवीन्द्रायनवं गोदेशानवं संपुरायनवं मरुदायनवं आमवमायनवं गुरुदेवदेनवं पुरुषोत्तमायनवं विनायनवं जयानवं सत्यसंघानवं दार्शयानवं सत्नापदयनवं जीवायनवं जीवनदाशनवं मुकुन्दायनवं अमितमरत्नाय विक्रमायनवं भोजनदानवं आनन्दात्मनानवं महादेव महादेशान्तकारवं अन्तकारवं अन्तकाजायनवं महारायनवं स्वाभायनवं स्वाभायनवं जितामित्राणं विजयप्रमोदायनवं आनन्दायनवं नन्दायनवं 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 विक्रमायनवं महार्षेणवं कपिलाचार्यनवं कृतज्ञानवं वेदिपदेनवं त्रिपदायनवं त्रिदाक्षायनवं महाशृङ्गायनवं प्रदाङ्गदेनवं महावराहनवं गोविन्दानवं सुषयनानवं कनकाङ्करेणवं गुह्यानवं गभीरायनवं गणानवं गुप्तायनवं चक्राधरायनवं वेदेनवं स्वाङ्गायनवं जितायनवं कृष्णायनवं दृढायनवं संघर्षणायनवं वरुणायनवं वरुणायनवं वृक्षायनवं वृक्षदाक्षायनवं महादेवं भगवदेनवं भगदेनवं भगनेनवं आनन्देनवं आनन्दायनवं ज्योतिषायनवं वरमानवं वरमानवं हरायनवं ज्योतिषायनवं हैष्टवं गसत्वानवं सतन्मानवं कण्ठपारणं धारणं दुर्गानवं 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 सर्वगानवं वाक्यवाचकं अयोग्यां त्रिसामेनवं सांभगानवं त्रिसामेकनवं वीरानिर्वाणवं वेशानवं भीषानवं समा संज्ञासुरेनवं शमानवं शान्तवं निष्ठायनवं शक्तेनवं परायनवं शुभाङ्गनवं शरदानवं नष्टेनवं कुमुदानवं कुमलेशानवं गोहितानवं गोप्तानवं गोप्तानवं भ्रमाक्षानवं प्रियानवं अयुक्तेनवं निवृत्तात्मनं संक्षेपनानवं श्रीमुक्तेनवं श्रीवत्सावक्षेणवं श्रीनिवासाय श्रीमदेनवं श्रीमदावरानवं श्रीदायनवं श्रीशायनवं श्रीनिवासाय श्रीधेनवं श्रीभवायनवं श्रीधरायनवं करायनवं जयजयनवं श्रीमदेनवं लोकत्रयाश्रयानवं सक्षायनवं संगायनवं सदानन्दायनवं नन्दयनवं ज्योतिर्वेश्वरं विदात्मयनवं वेदात्मयनवं सत्कीर्तयनवं आशिन्दसुन्दायनवं उदयनाशनभानवं जलक्षायनवं आदिशायनवं विसलक्षायनवं ग्रायनवं भूतायनवं भूतवेनवं भूषणायनवं भूतयनवं विश्वकाशोकरायनवं विश्वानुग्रहायनवं कुम्भायनवं विशुधायनवं विश्वसायनवं अप्रमेधायनवं प्रमेधायनवं प्रद्युम्नायनवं अमिताविक्रामायनवं अमितविक्रायनवं कालेनवं कालविघ्नेनवं वेदायनवं सौर्यनवं सौर्यनेश्वरायनवं त्रिलोकात्मनं त्रिलोकेशायनवं त्रिकेशानकेशघ्नेनवं हरयनवं कामदेवायनवं काममानवं कान्तिकामेनवं कान्तायनवं कृताकमेनवं हरदेशविषयनवं विष्णवेनवं वीरायनवं अनन्तायनवं धनुञ्जयायनवं ब्रह्मण्यायनवं ब्रह्मकृतेनवं ब्रह्मणेनवं ब्रह्माविवर्धनायनवं ब्रह्मविदेनवं ब्राह्मण्यायनवं ब्रह्मणायनवं ब्राह्मणेनवं ब्रह्मज्ञानवं ब्राह्मणप्रियायनवं महाकर्मायनवं महाकर्मणेनवं महादेशेनवं महारागायनवं महाकृतवेनवं महायज्ञायनवं महायज्ञायनवं महाहविषेनवं सव्यानवं समाप्रियायनवं स्तोत्रायनवं स्तोत्रयेनवं स्वात्रायनवं स्तोत्रेण रणप्रियायनवं पूर्णायनवं पुण्यापुरायत्रेनवं पुण्यायनवं पुण्यकीर्तनायनवं शायनवं ओम अनुजानवं दीर्घकारायनवं वसुवेदायनवं वसुप्रदायनवं वासुदेवायनवं वसवेनवं वसवनेनवं अभिषायनवं सकृतेनवं सकृतायनवं सज्जायनवं सद्भुतायनवं सत्राणायनवं सद्मसूराश्रेणायनवं यदुश्रेष्ठायनवं सन्निवासायनवं
भूतावासाय वासुदेवाय सर्वाश्रयाय आनराय धर्मज्ञाय धर्मज्ञाय धर्मदाय दुर्गाय दुर्गाय धराय वरायताय समूर्ते महामूर्ते देवताय अनेकमूर्ते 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 अव्यक्ताय शतमूर्ते सदानारायण शतमूर्तिष्ठाय हे सदानन्दाय एकस्मै एकस्मै सनातनाय कायानं कस्मैनं यस्मैनं तस्मैनं पदाय युक्ताय वन्दवेन भगवनाथाय माधवाय भगवतः सुवन्नरनाय हेमाङ्गाय वराङ्गाय गङ्गाङ्गाय विरघ्यं विरघ्यं विषमाय सुमेधार्वं मेधार्वं धराधराधराधरां विस्तार्वं रसार्वं सुरधार्वं सरदार्वं सुरधार्वं सर्वदार्वं भग्रान् निग्रहान् निग्रहार्वं जलगदाभ्यार्वं जलमूर्त्यार्वं जलभार्वं जलविभां जलुदेर्वं जलवात्मं जलुभैर्वं जगमाधुरं समावतेन वृद्धार्वं दुर्गार्वं दुर्गान् दुर्लभान् दुर्गान् दुरान् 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 सर्वान् लोकसारङ्गं संस्वादार्वं इन्द्रकर्मान् इन्द्रान् इन्द्रकर्म महाकर्मणेन कुलकर्मणेन प्रदागमनेन उद्भवान् सुन्दरार्वं सुन्दरार्वं सुलोचनार्वं आत्मार्वं भाग्यर्वं संग्रहर्वं जयन्तार्वं सर्वज्ञार्वं सर्वाभिन्दवेर्वं अक्षोभ्यार्वं सर्वभाग्यश्रेयर्वं महाहरदायर्वं महागत्तार्वं निष्ठानुष्ठार्वं महागत्तायर्वं निष्ठानुष्ठार्वं रेर्वं महाभूतार्वं महादेर्वं कुमुदार्वं कुन्दरार्वं कुन्दार्वं पट्टिन्यार्वं पावनार्वं अल्लार्वं प्रदाशार्वं हृदयर्वं सर्वज्ञार्वं सर्वलोकार्वं सुलभार्वं सर्वदार्वं विधार्वं विधार्वं चतुर्धामनार्वं चक्रुधार्वं उदुम्बरार्वं शारदार्वं चाणुरार्वं सहसार्वं सप्रीभां सप्रीरां सत्वानार्वं अमूर्तेर्वं अगाञ्चार्वं नियमार्वं अव्यायार्वं सत्यान् सत्विकान् सत्यार्वं सत्यवरार्वं भयप्रियार्वं प्रेम्यार्वं प्रियार्वं मधुवीर्वं रविर्वं मृगर्वं दुर्गान् सूर्यार्वं सावित्र्यार्वं हृदयर्वं विष्टार्वं विष्टार्वं रविलोचनार्वं अनन्तार्वं मधुवीर्वं मधुर्वं भोक्तेर्वं सुधार्वं नैवेद्यार्वं वेदार्वं विष्टार्वं शरीरार्वं नव्यार्वं नैवेनाथं नष्टार्वं विष्टार्वं अद्भुतान्तं सत्यार्वं अरोधनेन्द्रर्वं गुण्यं चक्रेण चक्रार्वं ऊर्जितां शास्त्रं सदायं सदकारवं सिद्धेरं सर्वदिकारवं अभिकारं परिदक्षिणार्वं दक्षिणार्वं क्षणार्वं वेदभयार्वं गुणहरिकीर्तां भूतार्वं दृढेर्वं पुण्यायर्वं दुसुप्नायर्वं वेदघ्नेर्वं दर्शनार्वं समदायर्वं देवनार्वं निरतार्वं अनन्तरूपायर्वं निरतार्वं स्तार्वं भयप्रेमर्वं भयप्रेमर्वं विजयार्वं व्याजार्वं मनादिर्यार्वं भरभरर्वं निष्ठार्वं लक्ष्मीर्वं रुद्राङ्गार्वं जनार्वं हेमार्वं भयपराक्रमं आधारलेन धातार्वं भूषार्वं पुष्पाहासार्वं प्रजापतिर्वं मुक्तकां प्रदायं प्राणयान प्राणदेवं प्राणजीवनां तत्त्वान् तत्त्वहेगात्रं जन्म मृत्यु जरा जन्म भोगवस्त्रां सौदां ददानं वृन्दावनं विज्ञानं विप्रदानं विक्रमदानं विक्रमदानं यज्ञानं यज्ञपदानं यज्ञवानां यज्ञपदानं यज्ञानं यज्ञपदानं यज्ञसाधनं यज्ञापदानं यज्ञगुह्यानं अन्नमदानं आत्मनं स्वयं जातं वैखासानं सामगानं अंडगावं सामगायवं सामगायवं देवगन्धानं हृदयनं गामनानं शङ्करदेवं चक्रनं जागरणं गदाधरं रथाङ्गपाणिनं अक्षोभ्यानं सौरानं श्रीमन्नारायणं जगदेवं लक्ष्मीनाथानं सर्वप्राणानं वरमाली गदेशार्के शङ्के जगन्नाथ श्रीमन्नारायण विष्णुर्वासुदेवं अभिरक्षतु ओम इदा द्वितीयोऽध्याय समाप्तः हिमे धूपाश्रुविना दिव्यधूपागाथा पूता ब्रह्म परित्रेण पूता सूर्यश्च राष्ट्रे लक्षानन्दोपगन्धं च मनं धूपमाघ्रापयामि देवं दर्शयामि उदितस्पर्शान् असौकश्च मह्यमावहत्येवञ्च दिशा दशद्वाराभैरति देवं दर्शयामि आगाघोर दिव्यजो మెసేజ్ పెట్టింది అయ్యారు ఈ బాబు తర్వాత నేను పోయిన ఆ రోజు మధ్యాహ్నం పోయేసరికి బాబాయ్ తీసుకొచ్చామా ఆ రోజు పొట్టతో లోమా గ్రావేంద్ర
दर्शयामि दुर्गां दर्शयामि दावं भोर्भवस्वध नैवेद्यं బొట్టు పట్టుకుందిగా 2 బొట్లు ఏ గారు వచ్చారు కదా అవునా రెడ్డి వచ్చాం జాగ్రత్త అక్కడ నేర్చేటప్పుడు ఓం రాణాయ శూన్యాయ స్వాహాయ సమాయ స్వాహ శ్రీ వెంకటేశ్వర స్వామి నారికేళ బలం ఓం నమో నారాయణాయ ఓం నమో భగవతే వాసుదేవాయ నారికేళ సకలోభారాన్ని నివేదయామి అమృతాభిధానమసి ఓగే వరైష్యక కోరయర్నాయక వృందేదరేర్దం ముక్తా తాంబూలం ప్రజగృహ్యతాం ముఖవాసనార్థం తాంప్యామి తాతామృగనాం సంసుధార్పయామి ఓం అధ ఉత్తర నీరాజనం హిరణ్యపాత్రం మధో పూర్ణం దదాతి మధవ్యోసానేతి ఏకదా బ్రహ్మణోపహతి ఏకదైవైజమానాయస్తే దదాతి ఏడుకొండవాడ వెంకటరమణ గోవింద గోవింద అధ వచ్చి అలా తీసుకోవడమ్మా దేవదేవాయ మహాదేవాయ తన్నో వెంకటేశ ప్రచోదయాత్ మే దేవత దివ్య సువర్ణ మంత్ర సంకల్పం ధారయామి మన్నో వరదో భవదధ తృతీయోధ్యాయ ప్రారంభః లాస్ట్ అండి మొత్తం వేసేస్తాం కదా ఎక్కువ వేసుకుంటాం ఓం విష్ణువే ఓం విష్ణువే విష్ణవే ఓం వశస్కారాయ ఓం భూతపదే ఓం ప్రభే ఓం భూతా భూతపదే ఓం భూతా హృదయ ఓం భావనాయ ఓం భూతాత్రే ఓం భూతమాయ ఓం భూతాత్రే పరమాత్మే ఓం ముక్తానాం పరమావదేవ్యాయ ఓం పురుషాయ ఓం సాక్షి క్షేత్రజ్ఞాయ ఓం క్షరాయ ఓం అక్షరాయ యోగాయ యోగనిదే ప్రధాన పురుషేశ్వరాయ ఓం నారసింహాయ ఓం శ్రీమదే ఓం కేశవాయ పురుషోత్తమాయ సర్వాయ ఓం सर्वाय नमः शिवाय नमः स्थानवे नमः प्रवतभये नमः भद्रे नमः व्याख्याय नमः संभाय नमः भावन भक्ते नमः भ्रमाय नमः प्रभवे नमः ईश्वराय नमः शंभवे नमः कृष्णाय नमः ईश्वराय शंभवे नमः आदित्याय नमः कृष्णाय नमः महासुराय नमः हरे नमः हरे नमः धात्रे धात्रे धातुत्वाय नमः प्रभवे नमः ऋषिकेशाय नमः पुत्राभाय नमः परप्राय नमः विश्वकर्मणे नमः मनवे नमः दृष्टाय नमः दृष्टाय नमः दृष्टाय नमः दृष्टाय नमः ध्रुवाय नमः अग्राय नमः दासुदाय नमः कृष्णाय नमः गोविदाक्षाय नमः दधराय नमः मंगलाय ईशानाय प्राणाय प्राणाय ज्येष्ठाय ज्येष्ठाय प्रजापते निरंजगर्भाय भूगर्भाय माधवाय मसूद्राय विक्रमाय धन्विने मेधाय विक्रमाय क्रमाय अनुत्तमाय दुराशाय कृतज्ञानाय हृदय आत्मवेदे सुरेश्वराय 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 शरणे प्रिया विश्ववेदे नमो सर्वदर्शनाय अजाय सर्वेश्वराय सिद्धाय सिद्धाय ओम नमो नारायणाय सत्याय समात्मे संविदाय समाय रुद्राय भगवे बभ्रवे विश्वयोगे श्रवदे आमृताय स्थानाय वरारोहाय महासभाय विसत्यराम जनार्दनाय वेदाय वेद विदाय वेदाय वैवेद्यान वैज्ञान सदा योगिन वेदघ्नेन माधवाय माधवेन मरीन्द्रेण महामायाय महास्वाहाय महावराय महावशेन महावीर्याय महादित्येन महादित्येन अनित्याय शिवसेन महे श्रीमतेन अमे यात्रेन महादुतेन महेश्वासाय महे भक्ताय वेदान्ताङ्गतेन महादेव महेश्वासाय महेभक्तेन श्रीदानदान श्रीनिवासाय सदाङ्गतेन ध्यान सुरानन्दाय गोविन्दाय गोविन्दाय मरीनो दामनां सायं सुवर्णाय भुजगोत्तमाय हिरण्यनाभ महाय स्वतापतये माधवतसेन मग्नाभाय प्रजापतेन आमृत्य सर्वेन सिंहासनाय कंधात्रेन
संधिमात्रे नमो स्थिराय नमो अजाय नमो विश्वदात्रे नमो सुरार्घ्ने नमो गुरुदेवे नमो गुरुदमाय नमो धामने नमो सत्याय नमो सत्यवरात्रे नमो निमुषाय नमो मयाय नमो सुरग्रे नमो वाचस्पते नमो उदार्य उदारदे नमो अग्रण्य नमो ब्राह्मण्य नमो न्याय नमो नेत्रे नमो समीराय नमो समसमुद्धे नमो विश्वात्रे नमो सहस्राक्षाय नमो सहस्रपदे नमो आवर्तनाय नमो अवृतात्माय नमो समृताय नमो समवर्धनाय वर्धनाय संवर्धकाय नमो महनये नमो अनिलाधन सनातन सुप्रधान प्रसन्नात्राय नमो धन्नाय नमो विश्वदे नमो विभवे नमो मुनिष्ठाय नमो सर्वे नमो सर्वाय नमो साधवे नमो जन्मे नमो नारायण नमो नारायण नमो संख्ये नमो प्रमेय नमो विशिष्टाय विष्णुवे नमो सूर्ये नमो सिद्धार्थाय नमो सिद्धाय नमो साधनाय नमो वृषाहीने नमो वृषभाय नमो वृषवे नमो वृषभर्वाय नमो वृषधराय नमो वर्धनाय नमो वर्धमानाय नमो विदाय नमो विदाय नमो विदाय नमो वर्धा दुर्धरा दुर्धा दुराध्राय नमो वाग्ने नमो महेन्द्राय नमो बुधाय नमो वासवे नमो नायिका रूपाय नमो भरवे नमो भविष्ठाय नमो प्रकाशाय नमो भविष्ठाय नमो प्रकाशात्रे नमो प्रदावदे नमो बुद्धाय नमो स्वस्थाक्षराय नमो मुक्ताय नमो चन्द्रां सवे नमो भागवते नमो अमृताय नमो भागवे नमो शैलवेन्द्रे नमो सूर्याय सुरेश्वराय जगदावसे नमो जगदे नमो सत्यनाम राक्रम भूतभव्या भावनाय नमो पावनाय नमो पावनाय नमो नगाय नमो आदाय कामग्ने कामग्ने नमो कामहृदे नमो कामदाय नमो कामाय नमो कामप्रदाय नमो विलासस्य नमो विलासवर्तनाय नमो मानैकमाय नमो महाजय नमो दृशाय नमो व्यक्तरूपाय नमो साधुय नमो आनन्दाय नमो इष्टाय नमो इष्टाय नमो इष्टाय नमो इष्टाय नमो सिकन्दे नमो उषाय नमो वृषाय नमो वृषघ्ने नमो वृषघ्ने नमो विश्वभावे नमो महेन्द्राय नमो महावेदाय नमो प्राणाय नमो प्राणाय नमो प्राणाय नमो सवादासानुजाय नमो व्यापारे नमो अधिष्ठाय नमो प्रमदाय नमो प्रतिष्ठाय नमो स्कन्धाय नमो दुर्याय नमो वरदाय नमो वायुवाय नमो वासुदेवाय नमो बृहद्वे नमो महद्गाय नमो महादेवाय नमो भद्राय नमो अशोकाय नमो दाराय नमो दाराय नमो सोराय नमो सोरे नमो आंजनेयस्त्राय नमो मनोकाराय नमो सदावर्ताय नमो भद्रे नमो भद्राय नमो दक्षाय नमो पद्मागर्भाय नमो हरे नमो हरे नमो दक्षाय नमो बलबलकृष्ण हरे कृष्ण दक्षाय नमो ममताय नमो मनुष्याय नमो गुरुध्वजाय नमो मनाय नमो शरभाय नमो भीमाय नमो समग्राय नमो हविष्ये नमो सर्वक्षणक्षणाय व्यक्षराय नमो रोहिताय नमो मार्गाय नमो हेतवे नमो दामोदराय नमो सहाय नमो हेदराय महाभागाय नमो मङ्गाय नमो भवाय नमो स्वभाय नमो देवाय नमो श्रीगर्भाय नमो परमेश्वराय नमो करणाय नमो करणाय नमो कप्ताय नमो विकर्ते नमो गुहाय नमो गुहाय नमो व्यवसाय नमो स्थान नमो स्थान स्थावराय भवाय नमो उदाय परधेन नमो सृष्टाय नमो दुष्टाय नमो सुमेक्षाय नमो रामाय विराय नमो वेदाय नमो मार्गाय नमो नेयाय नमो नयाय नमो मनाय नमो वीराय नमो श्रेष्ठे शक्तिमदां श्रेष्ठाय नमो धर्मरूपाय नमो महामगाय नमो नक्षत्रे नक्षत्रे नमो समाय नमो समाय नमो लक्ष्मी नमो महादेवाय नमो देवेशाय नमो देवले नमो उत्तराय नमो गोपदे नमो गोप्त्याय नमो ज्ञानगम्याय नमो पुरातनाय नमो हृदयाय नमो ढोक्त्याय नमो कवीन्द्राय नमो नमोरि दक्षाय नमो समत्राय नमो प्रदाय नमो समर्थाय नमो पुरहे नमो पुरहे नमो जया अग्रयाय नमो जया नमो सुसंगाय नमो सदाय नमो सत्नापदे नमो जय सत्नापदे जीवाय नमो विदाय नमो मुकुन्दाय नमो कृष्णाय नमो भवदेव नन्दाय नमो महादयातकं तगाय नमो आजाय नमो महार्षाय नमो महाभारताय नमो प्रमोदाय नमो आनन्दाय नमो नन्दाय नमो नन्दाय नमो ग्रहाय नमो हर्षाय नमो कविराय नमो प्रदक्षिणाय नमो मेदिवदाय नमो दक्षाय नमो द्विदक्षाय नमो महासिंहाय नमो कृदान्ताय नमो महावराय नमो गोविन्दाय नमो श्रीजनाय नमो करकाङ्गदीय नमो गुह्याय नमो गभीराय नमो गुहाय नमो गुप्ताय नमो जगदाय नमो वेदाय नमो स्वाङ्गाय नमो आयुधाय नमो कृष्णाय नमो षडाय नमो संकर्षणाय नमो वरुणाय नमो वारुणाय वारुणाय नमो वृक्षाय नमो वृषणाक्षाय नमो महानाय नमो महाभगते नमो भगवते नमो आनन्दे नमो नन्दिने नमो नन्दिन्याय नमो दुर्गाय नमो मनोहरे नमो हलायुधं गत्यां सूर्याचं सहस्रे नमो दशतमाय दुर्गन्धमाय नमो खण्डपरिणां धारणे दुर्गाय नमो शुष्टाय नमो दुर्गाय नमो सर्वभूते नमो वाजस्वे नमो आयुर्याय नमो त्रिसाम्ये नमो सामगाय नमो साम्ये नमो निर्वाय नमो निर्वाय नमो भेषाय नमो भेषे नमो
సంధ్యాసకృతాం శమనానువం శాంతానువం నిష్ఠానువం శాంతానువం సమరానువం సుభాగ్యానువం శాంతానువం సృష్టనువం కుముదానువం కుములేశాను గోదేం గోప్యాను గోప్యానువం గోపదేనువం ఔషధవాక్షానువం ప్రియానువం మధుమత్యాను ముక్తాత్మనువం అసంఖ్యాప్లేర్వం క్షేమా కృతేనవం శ్రీమక్షేమం శ్రీవాసానువం శ్రీపదేనవం శ్రీమతామరానువం శ్రీధానువం శ్రీశానువం శ్రీనివాసానువం శ్రీధేనువం శ్రీభానువం శ్రీధరాయువం శ్రీకరాయువం శ్రీశేనువం శ్రీపదేనవం త్రైలోక్యాత్రయో ఓం లోకత్రయాధానువం సక్షానువం స్వంగానువం స్వంగానువం శతానందానువం నందేనువం జ్యోతిర్గణేశ్వరాయువం గీతాత్మేవం విధేయాత్మేవం సత్యేనవం చిన్నసంధ్యాయువం ఉదీర్ణాయువం సర్వదా చక్షేవం అనీశాయువం శాశ్వతాయువం శాశ్వతాయువం విరాఘ్యం జోరేం జోరేం త్రిలోకేశం కేశం కార్యం హారేం కామదేవం కామానం కామేనం కాంతానం కులాగం విష్ణువేవం వీరానందానం ధనుంజానం బ్రహ్మజ్ఞానం బ్రహ్మకృతేవం బ్రహ్మణం బ్రహ్మవిజ్ఞానం బ్రహ్మవిజ్ఞానం బ్రహ్మణ్యా బ్రహ్మణానం బ్రాహ్మణేనం బ్రహ్మజ్ఞానం బ్రాహ్మణ ప్రియం మహాక్రమం మహాక్రమం మహాదేవం మహారగన్ మహాదేవం మహాజ్ఞానం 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 సవ్యాన సౌత్రయాన్ స్తోత్రాన్ స్తోత్రవేం స్తుతియానం స్తోత్రేనవం రణప్రియానం పూర్ణానం పూర్ణజ్ఞానం పుణ్యానం పుణ్యకీర్తనం మహావైనం మనోదివానం తీర్థకరానం తీర్థకరానం వసురేదానం వసుప్రదానం వాసుదేవానం వాసవేదేవం వసుప్రదానం అభిషేకం సత్యానం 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 సత్రాయణం రోధేనవం శ్రేష్టానం సన్నివాసం భూసమా శ్రీయాం మునాయం భూతాయం భూభివానం సర్వాదేవం ధర్మానం దత్తానం దుత్తానం దదాయం విశ్వమూర్తివం మహామూర్త్యాం దేవమూర్త్యాయ కుమూర్త్యాం కుమూర్త్యాం సదాయం సదాయవం సదాం ఏకస్మేవ నకయ నైకేనవం నకస్మేవం సవాయవం కాయానవం కస్మేవం యస్మేనవం తస్మేనవం పదాయాసుదాయవం లోకమందాయవం లోకమందవేం లోకనాథాయవం మాధవాన్ భక్తోత్తర సువర్ణవర్ణాయం హేమాంగాన్ వరాంగాన్ చంద్రాంగదేవం వీరాఘ్నేనవం విషమాయవం శూన్యాయవం గురుదాయనవం మచరాయవం మాచరాయవం మానేనవం మాన్యాయవం మాఘానవం సుమేధాయవం మేధాయవం ధన్యానం సర్వదా గదాగ్రజానం చతుర్మూర్త్యానం చతుర్వేద విధానం చతురేకపాదం సమావర్తానం దుర్గానం దుర్లభానం దుర్గానం శుభాంగారం లోకధారంగా సుందరమేనం తందువర్ధనాన్ని కర్మ మహాకర్మణేన కృతకర్మణేన ఉదాంగమైన ఉద్భవాన్ సుందానం ధర్మాభానం సర్వవిద్యేవం సవర్ణ బిందవేనవం మహాకర్తాయవం మహాభూతాయవం మహాదేవం కుముదానం కుంద్రానం కుందానం వశిన్యాం పావనాయవం అన్నాం జగదానం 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 రేపురం దుంబ్రాణవం జ్ఞానానం శ్రీశామరాజం మహాసహస్రాయనం సంవిధానం సత్యేవం సత్వానవం కృతేనవం అనాఘాయవం అజింత్యాయవం భయకృతేనవం భయనాయకం భయం భయం ప్రాగం ధ్యానం సర్వధన భారతేనం యోగేనం యోగినేం యోగీశానం క్షమాయవం సుపన్నాం భగవాన్ ధనుధ్యానం దండాయవం దండాయవం దండామయం అమరాయనం సమయాయవం నిరంతరాయవం న్యాయనిమాయాయవం మయాయవం సత్యాన సాత్విక సత్యాయవం సత్యభ్రాయవం అభిప్రాయవం ప్రియారోహాయవం హర్యాయవం ప్రియగురువం సురేనవం ఉదయనవం విదురేనవం రవ్యానవం ఇష్టాయవం కొద్ది కొంచెం అష్టాయవం ఇష్టాయవం అవిలోచనానందానం ముద్రయానం సుఖదాయం అంత దగ్గర కానీ పళ్ళె అర్ధాంతర సనాతన సమా పళ్ళె వేసేయండి దక్షిణాయం పూర్ణాయం ఆరోగ్యేను ఆరోగ్యేను ఆగ్రహణ కొండేను చక్రమేను విక్రమేను బుద్ధిదాం శాస్త్రం శ్రీరాం శరగేవం ఆక్రోరాం వేద దక్షిణాయం దక్షిణాయం క్షమినాపరాయం విద్వత్తాం వేదవయాం పుణ్యాయనం సుస్వప్నాయనం వీరఘ్నేయం దక్షిణాయం దంతాయం గిరినాయ పరిస్థానం
పుష్పారాయణం ప్రజాగరాన్ ఉద్ధరాన్ ప్రతాయ ప్రాణ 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 ప్రాణదేవాను తా ప్రాణాయాను ప్రాణ భృతేను కాత్రేవం భౌత్రాను సంతారాయణ సుందరాను సుందరేవం ప్రజాను యజ్ఞాయన యజ్ఞవదేను యజ్ఞాయన యజ్ఞాయన యజ్ఞవాహన యజ్ఞవదేను యజ్ఞవదేవం యజ్ఞేవం యజ్ఞాభుజేన యజ్ఞాయన యజ్ఞభుజేన యజ్ఞవిజ్ఞాన ఆనదాయవం మాకేయం స్వయం ధ్యానాయవం వైఖాయం సామ్రాయం దేవిందానం దివ్యానం అపాజ పాపనాయానం సంప్రదాయం మంగళం జగదేవం సర్వధర్మం గదాధారం రథాంగపాణవం అక్షోభ్యావం సర్వభ్యాం శ్రీమన్నారాయణవం సర్వాధారం లక్ష్మీనాథాయవం సర్వహరాప్రహదాయవం వనమారీం గదేశార్కే శంకే చక్రే చక్రనందకే శ్రీమన్నారాయణో విష్ణుర్వాసుదేవోభిరక్షతో వనమారీ గదేశార్కే శంకే చక్రే చక్రనందకే శ్రీమన్నారాయణో విష్ణుర్వాసుదేవోభిరక్షతో వనమారీ గదేశార్కే శంకే చక్రే చక్రనందకే శ్రీమన్నారాయణో విష్ణుర్వాసుదేవోభిరక్షతో ఓం నమో నారాయణాయ ఓం కేశవాయ ఓం నారాయణ ఓం మాధవాయ నమః ఓం గోవిందాయ నమః ఓం విష్ణువే నమః ఓం మధుసూదనాయ నమః ఓం త్రివిక్రమాయ నమః ఓం వామనాయ నమః ఓం శ్రీధరాయ నమః ఓం ఋషికేశాయ ఓం పద్మనాభాయ ఓం దామోదరాయ ఓం శంకరాయ నమః ఓం వాసుదేవాయ నమః కొబ్బరికాయ తీసుకొస్తున్నాడు ప్రద్యుమ్నాయ ఓం వ్యాసనాయ ఓం దక్షాయ ఓం శ్రీరాయ ఓం నరసింహాయ ఓం అచ్యుతాయ ఓం జనార్దనాయ ఓం భువేంద్రాయ ఓం హరే నమః శ్రీకృష్ణాయ నమః శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః ఓం నమో వెంకటేశాయ అక్కడ కొట్టండి సరస్వతి ముందర కొట్టండి నానావిధ పుష్పదాం సమర్పయామి కొట్టి తీసుకురాకండి గురుగారు మీ వల్ల ఇవాళ ఏకాదశి రోజు ఆయన మీ నిజంగా మీరు మా బాబాయ్ చెప్పాడు మా బాబాయ్ వల్ల మీరు బాబాయ్ ఏంటి? నువ్వు రాంబాబు అంటే ఎవరు అనుకున్నా నువ్వు శ్రీనివాస్ అంటే అది ఏంటి? ఇవాళ ఏకాదశి ఎంత పని చేసి బాబాయ్ నేను రామపురం నుంచి నాకు మంత్రాలు నేర్పాడండి నాకు మంత్రాలు నేర్పాడండి మా బాబాయ్ రామపురం నేను మర్చిపోను ఇద్దరం అక్కడనే ఉన్నాం. మా బాబాయ్ నేను మర్చిపోను ఎప్పుడైనా పిల్లలు మర్చిపోకూడదు. ఓం మంగళవరదనాగంధే సర్వదః ఆగ్రే సర్వదేవానాం ధూపోయం ప్రదదాహం ఉండేయా? భూమాగ్రహవయామి ఈ మరి నాకు. ఇవ్వండి. ఓమాఘ్రాపయామి ఓం భూర్భవస్వః ఓం సర్వేంద్రం భర్గో దేవస్య ధీమహి ధియో యః ఇదంటే నవీనం బ్రహ్మ భూర్భవస్వరం రెండు పళ్ళు ఉంచుకోకూడదు కాంబోని వచ్చారా వాళ్ళు కొబ్బరి రెడ్డి అయ్యా ఇస్తాను నైవేద్యం ఓం తాంబూలం భోగి బలిష్ట కపూర నాగవల్లీరం తాంబూలం ప్రతిగృహితాం హిరణ్యగర్భగర్భస్థం హిమబీజం విభావసు అనంత పుణ్యఫలప్రదం తాంబూలం బలిష్ట తామహప్రమద ఉత్తర నీరాజం హిరణ్యపాత్రం పూర్ణ బ్రహ్మ లోపలికి రాగా నేను ఇక్కడ ఉంటాను లడ్డుతో నువ్వు జరుగుతుంది ఉన్నాడు నేను చెప్తా నువ్వు అక్కడికి కౌంటర్ దగ్గరికి రా కౌంటర్ దగ్గరికి రాగానే ఫోన్ చేస్తాను మనిషిని పంపిస్తున్నాడు ఓం సంతాయ కళ్యాణధయే హృదయర్థినాం శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం మంగళం కోసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనోజాయ సార్వభౌమాయ మంగళం వేద వేదాంత వేద్యాయ మేఘశ్యామలమూర్తే
महनीय गुणात्मने चक्रवर्ती तनूजाय सार्वभौमाय मंगलम् नीलाचल निवासाय नित्याय परमात्मने सुभद्रा प्राणनाथाय जगन्नाथाय मंगलम् आंध्रकर्पूरिक्त मंगलयामि निराजनानन्तरं पुष्पार्घ्यं समर्पयामि ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద ఆపదలవాడ అనాథక్షణ గోవింద గోవింద అన్నదాన ప్రభు గోవింద గోవింద ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద రాజాయ ప్రసయ్య సాహినే మై శ్రవణాయ గున్మహే समे कामन् कामकामाय वैद्युं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरार्नमः शरदि भूतेषु ग्रहायां विश्वभूतिषु जस्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्म अधैतं च निर्वपदि यज्ञा वै विष्णुः यज्ञ एवं प्रतिष्ठते स्तोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् देवे च विद्महे विष्णुपत्नी तन्नो लक्ष्मी प्रचोदयात् धनुर्धराग्ने संपत्ति तन्नो धरा प्रचोदयात् श्रीदेवी भूदेवी समेत श्री वेंकटेश्वर परब्रह्मणे नमः सुवर्णवेददिव्यं पुष्पाञ्जलिं समर्पयामि यानि काञ्च पापनिर्मान् तपदानि च तानि तानि पुरुष्यन्ते वृक्षपदे पदे पावो हं पापकर्म हं पापात्मा पावनं भव त्राहि मां कृपया देवः शरणागतोऽस्व अन्यथा शरणन्नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष श्रीदेवी भूदेवी समेत श्री वेंकटेश्वर परब्रह्मणे नमो नमः प्रदक्षिणपूर्वक नमस्कारां समर्पयामि अपराधपूर्वक नमस्कारां समर्पयामि पुरसासर साधुष्या मनसा वचना तथा पद्भ्यां कराभ्यां कर्णाभ्यां अपराधशास्त्राणि क्रियन्ते हर्न समया दवसम् इमामत्वक्षमस्य श्री वेंकटेश्वर परब्रह्मणे नमः अपराधपूर्वक नमस्कारां समर्पयामि यस्य स्मृत्या नमो धारयामि समर्पयामि आद्रव्यामि अश्वारोहणं गजाननं समस्तराजोपचार दैवोपचार भक्तोपचार समर्पयामि यस्य स्मृत्या रामोक्त्या तव पूजा कदाशु न्यूनं सम्पूर्णं यशज्जा वन्दे तपच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं वेङ्कटेश्वर यत्पूजितं मया देवः परिपूर्णं ददस्तुते अनया ध्यानावाहनादिषोडशपरपूजया च भगवान् सर्वात्मकः सर्वं श्रीदेवी भूदेवी समेत श्रीवेङ्कटेश्वर स्वामी देवता परब्रह्मार्पणमस्तु वरदा भवन्तु స్వామి ఆ అరటి పండ్లు అవన్నీ ఎలకలు పాడు చేసి श्रीमान् अस्य जमानस्य गोत्रोद्भवस्य नामधेयस्य गोत्रस्य श्रीमान् गोत्रोद्भवस्य कश्यप गोत्रोद्भवस्य प्रियरञ्जन दास नामधेयस्य गीता नामधेयस्य सरला नामधेयस्य जनरञ्जन दास नामधेयस्य सकलशिवं शरीर संपूर्ण आरोग्यदा सिद्ध्यर्थं श्री वेंकटेश्वर देवता अनुग्रह प्रसाद सिद्ध्यर्थं श्रीमान् सिंहस्य गोत्रोद्भवस्य धनञ्जय गोत्रोद्भवस्य विष्णुवर्मस्य धर्मदिनस्य जयलक्ष्मीनां देवत्याः सौभाग्यवत्याः शरीर संपूर्ण आरोग्यदा सिद्ध्यर्थं प्रेम अजित परमस्य उन्नत उद्योगस्थान सिद्ध्यर्थं शरीरग्रमेव पाणिग्रहण योग्यता सिद्ध्यर्थं वंशाभुत्यर्थं गोत्राभुत्यर्थं श्री वेंकटेश्वर स्वामी संपूर्ण प्रसाद सिद्ध्यर्थं श्रीमन्तः आत्रेय गोत्रोद्भवस्य श्रीनिवास नाम देशस्य श्रीदेवी धर्मदेवस्य श्रीदेवी नाम देशस्य चिन्मयी वदश्री नाम देशस्य रमा कार्तिकेय नाम देशस्य संकल्पित सकल कार्याणां सकलश्रेयोपयुद्धं उन्नत उद्योगस्थान सिद्ध्यर्थं शीघ्रमेव नूतन गृह प्रवेश योग्यता सिद्ध्यर्थं संकल्पित कार्याणां सानुकूल्यता प्रसिद्ध्यर्थं ओम यो वैदं ब्रह्मणो वेद अमृतेन उदयं वरीं तस्मै ब्रह्मज ब्रह्मा च आयुक्कीर्तिं प्रजां ददुः भागदेवैनं प्रणयति ब्राह्मण आयुषवर्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति देवतीर्वै देवताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविधिभ्यो दिवे दिवे नमस्कुर्यान्न श्रीलङ्की एतयेधेत एव देवता प्रीणाति पर्याप्यानन्तरायाश्च सर्वोत्तमोत्तरभवति
ఓం సర్వత్ర భవతి సర్వమేవ నోతి సర్వైర్జుత్పతిః సర్వమేవ ఆప్నోతి సర్వం జయతి సతం జయ వర్ధమానా వర్ధమాచ్యవాన్ భవతి సర్వంతం భవతి సమైశ్వర్యం భవతి సమ్యసందేర్ఘమాయోః అస్యజమానం సకుటుంబానాం సబాంధవానాం కుటుంబానాం క్షేమస్థైర్యధైర్యవీర్య విజయ అభయాయ రాజసయాభివృద్ధిరస్తు దాస్తు ధర్మార్థకాం మోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధిరస్తు యజమానస్తమనో అభీష్టదా ప్రసిద్ధిరస్తు యజమానస్య సకల కార్యేషు నిర్విఘ్నం సమాప్తోస్తు యజమానస్య శ్రీ వెంకటేశ్వర దేవతానుగ్రహ ప్రసాద్య సర్వకార్యాణం సఫలీకృత సిద్ధిరస్తు మనోభీష్టదా ప్రసిద్ధిరస్తు శరీర సంపూర్ణ ఆరోగ్యదా సిద్ధిరస్తు పుత్రపౌత్రాభివృద్ధిరస్తు వంశాభివృద్ధిరస్తు గోత్రాభివృద్ధిరస్తు శ్రీ వెంకటేశ్వర దేవతానుగ్రహ ప్రసాద్య సర్వకార్యాణం సఫలీకృత సిద్ధిరస్తు సకల శ్రేయోభివృద్ధిరస్తు యజమానస్య కామాః. భక్తులందరికీ ధన్యవాదాలు. ఈరోజు శ్రీకరం పూజ యాప్ ద్వారా పూజలు పెంచుకున్న ప్రతి భక్తులకి కూడా శ్రీ వెంకటేశ్వర స్వామి యొక్క దివ్య ఆశీస్సులు కలిగి వారి యొక్క మనస్సంకల్పాలు నెరవేరాలని మనసా వాచా కర్మ కోరుకుంటున్నాం. ధన్యవాదాలు.